श्री जगदम्बिकायै नमः। ऋषय ऊचुः को असौ पुरुरवा राजा का उर्वशी देवकन्यका कथं कष्टं च सम्प्राप्तं तेन राज्ञा महात्मना सर्वं कथानकं ब्रूहि रोमहर्षणज अधुना श्रोतुकामा वयं सर्वे त्वन्मुख अम्बोज अब्जच्युतं रसम् अमृतादपि मिष्टाते वाणी सूत रसात्मिका न तृप्यामः वयं सर्वे सुदया च यथा अमराः। सूत उवाच शृणुध्वं मुनयः सर्वे कथां दिव्यां मनोरमा वक्ष्यामि अहं यथा बुद्ध्या श्रुतां व्यासवरोत्तमात्। गुरोः तु दयिता भार्या तारा नाम इति विश्रुता रूपयौवनयुक्ता सा चारु अङ्गी मदविह्वला गता एकदा विदोः धाम यजमानस्य भामिनी दृष्टा च शशिना अत्यर्थं रूपयौवनशालिनी कामातुरः तदा जातः शशिमुखीं प्रति सापि वीक्ष्य विदुं कामं जाता मदपीडिता तौ अन्योन्यं प्रेमयुक्तौ स्मरार्तौ च बभूवतुः तारा शशि मदोन्मत्तौ कामबाण प्रपीडितौ रेमाते मदमत्तौ तौ परस्परस्पृहा अन्वितौ दिनानि कतिचित् तत्र जातानि रममाणयोः बृहस्पतिः तु दुःखार्तः ताराम् आनयितुं गृहं प्रयशयामास शिष्यं तु न आयाता सा वशीकृता पुनः यदा शिष्यं परावर्तत चन्द्रमाः बृहस्पतिः तदा क्रुद्धः जगाम स्वयमेव हि गत्वा स्वगृहं तत्र वाचस्पतिः उदारधीः उवाच शशिनं क्रुद्धः स्मयमानं मदान्वितं किं कृतं किल शीतांशो कर्म धर्म विगर्हितं रक्षिता मम भार्या इयं सुन्दरी केन हेतुना तव देव गुरुश्च अहं यजमानो असि सर्वथा गुरु भार्या कथं मूढ भुक्ता किं रक्षिता अथवा ब्रह्मः हेमहारी च सुरापः गुरुतल्पगः महापातकिनः हि एते संसर्गी च पंचमः महापातकयुक्तः त्वं दुराचारः अतिगर्हितः न देवसदन अर्हः असि यदि भुक्ता इयम् अङ्गना मुञ्च इमाम् असि तापाङ्गीं नयामि सदनं मम नीच उद्वक्ष्यामि नो चेत् वक्ष्यामि दुष्टात्मन् गुरुदार अपहारिणम् इत्येवं भाषमाणं तमुवाच रोहिणीपतिः गुरुं क्रोधसमायुक्तं कान्ताविरह दुःखितम् इन्दुरुवाच क्रोधाते तु दुराराध्या ब्राह्मणाः क्रोधवर्जिताः पूजार्हाः धर्मशास्त्रज्ञाः वर्जनीयाः ततो अन्यथा आगमिष्यति सा कामं गृहं ते वरवर्णिने अत्र एव संस्थिता बाला काते हानिः इह अनग इच्छया संस्थिता च अत्र सुखकामार्थिनी हि सा दिनानि कतिचित् स्थिता स्वेच्छया च आगमिष्यति त्वया एव उदाहृतं पूर्वं धर्मशास्त्रमतं तथा न स्त्री दुष्यति चारेण न विप्रः वेदकर्मणा इत्युक्तः शशिना तत्र गुरुः अत्यन्तदुःखितः जगाम स्वगृहं तूर्णं चिन्ताविष्टः स्मरातुरः दिनानि कतिचित् तत्र स्थित्वा चिन्तातुरो गुरुः ययौ अथ गृहं तस्य त्वरितः च औषधीपतेः स्थितः क्षत्रा निषिद्धः असौ द्वारदेशे रुषान्वितः न आजगाम शशि तत्र चुकोप अति बृहस्पतिः अयं मे शिष्यतां यातः गुरुपत्नीं तु मातरं जग्राह बलतः अधर्मी शिक्षणीयः मया अधुना उवाच वाचं कोपात्तो द्वारदेशस्थितो बहिः किं शेषे भवने मन्द पापाचार सुरादम देहि मे कामिनीं शीघ्रं नो चेत् शापं ददामि अहं करोमि भस्मसात् नूनं न ददासि प्रियां मम सूत उवाच क्रूराणि च एवम् आदीनि भाषणानि बृहस्पतेः श्रुत्वा द्विजपतिः शीघ्रं निर्गतः सदनात् बहिः तमुवाच हसन् सोमः किमिदं बहुभाषसे न ते योग्या असितापाङ्गी सर्वलक्षणसंयुता कुरूपां च स्वसदृशीं गृहाण अन्यां श्रियं द्विज भिक्षुकस्य गृहे योग्या न ईदृशी वरवर्णिनी रतिः स्वसदृशे कान्ते नार्याः किल निगद्यते
त्वं न जानासि मन्दात्मन् कामशास्त्र विनिर्णयं यथा इष्टं गच्छ दुर्बुद्धे न अहं दास्यामि कामिनी यच्छक्यं कुरु तत्कामं न देया वरवर्णिनी कामार्थस्य च तेषापः न मां बाधितुमर्हति न अहं ददे गुरो कान्तां यदा इच्छसि तथा कुरु सूत उवाच इत्युक्तः शशिना च इज्यः चिन्ताम् आप वृषान्वितः जगामतरसा सद्म क्रोधयुक्तः शचीपतेः दृष्ट्वा शतक्रतुः तत्र गुरुं दुःखातुरं स्थिरं पाद्य अर्घ्य आचमनीयाद्यैः पूजयित्वा सुसंस्थितः पप्रच परम उदारः तं तथा अवस्थितं गुरुं का चिन्ता ते महाभाग शोकार्तौ असि महामुने केन अपमानितो असि त्वं मम राज्ये गुरुश्च मे त्वद् अधीनम् इदं सर्वं सैन्यं लोक अधिपैः सह ब्रह्मा विष्णुस्तदा शम्भुः ये च अन्ये देवसत्तमाः करिष्यन्ति च साहाय्यं का चिन्ता वद साम्प्रतं गुरुरुवाच शशिना अपहृता भार्या तारा मम सुलोचना न ददाति स दुष्टात्मा प्रार्थितो अपि पुनः पुनः किं करोमि सुर ईशान त्वम् एव शरणं मम साहाय्यं कुरु देवेश दुःखितो अस्मि शतक्रतो इन्द्र उवाच मा शोकं कुरु धर्मज्ञ दासो अस्मि तव सुव्रत आनयिष्यामि अहं नूनं भार्यां तव महामते प्रेषिते चेत् मया दूते न दास्यति मदाकुलः ततो युद्धं करिष्यामि देवसैन्यैः समावृतः इति आश्वास्य गुरुं शक्रः दूतं वक्तृविचक्षणं प्रेषयामास सोमाय वार्ताशंसिनम् अद्भुतं स गत्वा शशिलोकं तु त्वरितः सुविचक्षणः उवाच वचनेन एव वचनं रोहिणीपतिं प्रेषितो अहं महाभाग शक्रेण त्वां विवक्षया कथितं प्रभुना यच्च तद्ब्रवीमि महामते धर्मज्ञो असि महाभाग नीतिं जानासि सुव्रत अत्रिः पिता ते धर्मात्मा न निन्द्यं कर्तुमर्हसि भार्या रक्ष्य सर्वभूतैः यथाशक्तिः अतन्द्रितैः तदर्थे कलहः कामं भविता न अत्र संशयः यथा तव तथा तस्य यत्नः स्याद् द्वाररक्षणे आत्मवत् सर्वभूतानि चिन्तय त्वं सुधानिधे 28 ते कामिन्यः दक्षजाः शुभाः गुरुपत्नीं कथं भोक्तुं त्वम् इच्छसि सुधानिधे स्वर्गे सदा वसन्ति एताः मेनकाद्या मनोरमाः भुङ्क्ष्वताः स्वेच्छया कामं मुञ्च पत्नीं गुरोः अपि ईश्वराः यदि कुर्वन्ति जुगुप्सितम् अहन्तया अज्ञाः तद् अनुवर्तन्ते तदा धर्मक्षयः भवेत् तस्मात् मुञ्च महाभाग गुरोः पत्नी मनोरमां कलहः त्वन्निमित्तो अद्य सुराणां न भवेत् यथा सूत उवाच सोमः शक्रवचः श्रुत्वा किञ्चित् क्रोधसमाकुलः भङ्ग्या प्रतिवचः प्राह शक्रदूतं तदा शशी इन्दुरुवाच धर्मज्ञो असि महाबाहो देवानामधिपः स्वयं पुरोदापि च ते तादृकयुवयोः सदृशीः मतिः पर उपदेशे कुशलाः भवन्ति बहवः जनाः दुर्लभः तु स्वयं कर्ता प्राप्ते कर्मणि सर्वदा बार्हस्पत्या प्रणीतं च शास्त्रं गृह्णन्ति मानवाः किं विरोधो अत्र देवेश कामयानां भजन् श्रियं स्वकीयं बलिनां सर्वं दुर्बलानां न किञ्चन स्वीया च परकीया च भ्रमो अयं मन्दचेतसां तारामयी अनुरक्ता च यथा न तु तथा गुरौ अनुरक्ता कथं त्याज्या धर्मतः न्यायतः तथा गृह आरम्भः तु विरक्तायां कथं भवेत् विरक्ता इयं यदा जाता चकमे अनुजकामिनी न दास्ये अहं वरारोहां गच्छदूत वद स्वयं ईश्वरोऽसि सहस्राक्ष यद् इच्छसि कुरुष्व तत् सूत उवाच इत्युक्तः शशिनादूतः प्रययौ शक्रसन्निधिं इन्द्राय आचष्ट तत्सर्वं यदुक्तं शीतरश्मिना तुराषाडपि तच्छ्रुत्वा क्रोधयुक्तः बभूवः सेना उद्योगं तथा चक्रे साहाय्यार्थं गुरोः विभुः शक्रस्तु विग्रहं श्रुत्वा गुरुद्वेषात् ततो ययौ मा ददस्व इति तं वाक्यम् उवाच शशिनं प्रति साहाय्यं ते करिष्यामि मन्त्रशक्त्या महामते भविता यदि सङ्ग्रामः तव च इन्द्रेण मारिष शङ्करः तु तद् आकर्ण्य गुरुदार अविमर्शनं गुरुशत्रुं
भृगुं मत्वा साहाय्यम् अकरोत्। तदा सङ्ग्रामः तु तदा वृत्तः देवदानवयोः द्रुतं बहूनि तत्र वर्षाणि तारकासुरवत् किल। देवासुरकृतं युद्धं दृष्ट्वा तत्र पितामहः हंसारूढः जगाम आशु तं देशं क्लेशशान्तये। राखापतिं तदा प्राह मुञ्च भार्यां गुरोः इति, नो चेद् विष्णुं समाहूय करिष्यामि तु संक्षयम्। भृगुं निवारयामास ब्रह्मा लोकपितामहः, किम् अन्याय मतिः जाता सङ्गदोषात् महामते। निषेधयामास ततो भृगुः तं च ओषधीपतिं, मुञ्च भार्यां गुरोः अद्य पित्रा अहं प्रेषितः तव। सूत उवाच द्विजराजस्तु तच्छ्रुत्वा भृगोः वचनमद्भुतं, ददौ च तत्प्रियां भार्यां गुरोः गर्भवतीं शुभां। प्राप्य कान्तां गुरुः हृष्टः स्वगृहं मुदितो ययौ, ततो देवाः ततो दैत्या ययुः स्वान् गृहान् प्रति। ब्रह्मा स्वसदनं प्राप्तः कैलासं चापि शङ्करः, बृहस्पतिः तु सन्तुष्टः प्राप्य भार्यां मनोरमा। ततः कालेन कियता तारा असूत सुतं शुभं, सुदिने शुभनक्षत्रे तारापति समं गुणैः। दृष्ट्वा पुत्रं गुरुः जातं चकार विधिपूर्वकं, जातकर्मादिकं सर्वं प्रहृष्टेन अन्तरात्मना। श्रुतं चन्द्रमसा जन्म पुत्रस्य मुनिसत्तमाः, दूतं च प्रेषयामास गुरुं प्रति महामतिः। न च अयं तव पुत्रो अस्ति मम वीर्यसमुद्भवः, कथं त्वं कृतवान् कामं जातकर्मादिकं विधिं। तच्छ्रुत्वा वचनं तस्य दूतस्य च बृहस्पतिः उवाच, मम पुत्रः मे सदृशः न अत्र संशयः। पुनः विवादः सञ्जातः, मिलिता देवदानवाः युद्धार्थम् आगताः, तेषां समाजः सम् अजायत। तत्र आगतः स्वयं ब्रह्मा शान्तिकामः प्रजापतिः, निवारयामास मुखे संस्थितान् युद्धदुर्मदान्। तारां पप्रच्छ धर्मात्मा, कस्य अयं तनयः शुभे। सत्यं वद वरारोहे यथा क्लेशः प्रशाम्यति। तमुवाच असितापाङ्गी लज्जमानापि अधोमुखी, चन्द्रस्य इति शनैः अन्तः जगाम वरवर्णिनी। जग्राह तं सुतं सोमः प्रकृष्टेन अन्तरात्मना, नामचक्रे बुध इति जगाम स्वगृहं पुनः। ययौ ब्रह्मा स्वकं धाम सर्वे देवाः स वासवाः, यथा आगतं गतं सर्वैः सर्वशः प्रेक्षकैः जनैः। कथिता इयं बुध उत्पत्तिः गुरुक्षेत्रे च सोमतः, यथा श्रुता मया पूर्वं व्यासात् सत्यवती सुतात्। इति श्रीमद्देवी भागवते महापुराणे अष्टादशसाहस्र्यां संहितायां प्रथमस्कन्धे बुध उत्पत्तिः नाम 11 जगदम्बार्पणमस्तु। अथ 12 सूत उवाच, ततः पुरूरवाजज्ञे इळायां कथयामि वः। बुधपुत्रः अतिधर्मात्मा यज्ञकृद्दानतत्परः, सुद्युम्नः नाम भूपालः, सत्यवादी जितेन्द्रियः। सैन्धवं हयमारुह्य चचार मृगयां वने, युतः कतिपय अमात्यैः दर्शितचारुकुण्डलः। धनुः आजगवं बद्ध्वा बाणसङ्गं तथा अद्भुतं स भ्रमन् तद्वनोद्देशे हन्यमानः रुरून् मृगान्, शशांश्च सूकरांश्चैव खड्गांश्च गवयांस्तथा शरभान् महिषांश्चैव सांबरान् वनकुक्कुटान्। निघ्नन् मेध्यान् पशून् राजा कुमारवनम् आविशत्। मेरोः अधस्थले दिव्यं मन्दारद्रुमराजितम्, अशोकलतिकाकीर्णं बकुलैः अधिवासितं, सालैः तालैः तमालैश्च चम्पकैः पनसैः तथा आम्रैः नीपैः मधुकैश्च माध्वीमण्डप आवृतं। दाडिमैः नारिकेलैश्च कदलीखण्डमण्डितं, यूतिका मालती कुन्दपुष्प वल्ली समावृतम्। हंस कारण्डव आकीर्णं कीचकध्वनिनादितं, भ्रमर अळिरुध आरामं वनं सर्वसुखावहं। दृष्ट्वा प्रमुदितः राजा सुद्युम्नः सेवकैः वृतः, वृक्षान् सुपुष्पितान् वीक्ष्य कोकिलारावमण्डितान्। प्रविष्टः तत्र राजर्षिः, स्त्रीत्वम् आप
क्षणात् ततः अश्वो अपि वडवा जातः चिन्ताविष्टः स भूपतिः किम् एतद् इति चिन्तार्थः चिन्तयानः चिन्त्यमानः पुनः पुनः दुःखं बहुतरं प्राप्तः सुद्युम्नः लज्जयान्वितः किं करोमि कथं यामि गृहं श्रीभावसंयुतः कथं राज्यं करिष्यामि केन वा वञ्चितो हि अहं ऋषय ऊचुः सूत आश्चर्यमिदं प्रोक्तं त्वया यल्लोमहर्षण सुद्युम्नः स्त्रीत्वम् आपन्नः भूपतिः देवसन्निभः किं तत्कारणम् आचक्ष्व वने तत्र मनोहरे किं कृतं तेन राज्ञा च विस्तरं वद सुव्रत सूत उवाच एकदा गिरिशं द्रष्टुं ऋषयः सनकादयः दिशो वितिमिर आभासाः कुर्वन्तः सम् उपागमन् तस्मिंश्च समये तत्र शङ्करः प्रमदायुतः क्रीडासक्तः महादेवः विवस्त्रा कामिनी शिवा उत्सङ्गे संस्थिता भर्तु रममाणा मनोरमा तान् विलोक्य अम्बिका देवी विवस्त्रा भर्तुरङ्कात् समुत्थाय वस्त्रमादाय पर्यदात् लज्जाविष्टा स्थिता तत्र वेपमाना अतिमानिनी ऋषयो अपि तयोः वीक्ष्य प्रसङ्गं रममाणयोः परिवृत्य ययुः तूर्णं नरनारायण आश्रमम् ह्रीयुतां कामिनीं वीक्ष्य प्रोवाच भगवान् हरः कथं लज्जातुरा असि त्वं सुखं ते प्रकरोमि अहम् अद्य प्रभृति यो मोहात् पुमान् को अपि वरानने वनं च प्रविशेत् एतत् स वै योषित् भविष्यति इति शब्दं वनं तेन ये जानन्ति जनाः क्वचित् वर्जयन्ति इह ते कामं वनं दोषसमृद्धिमत् सुद्युम्नः तु तद् अज्ञानात् प्रविष्टः सचिवैः सह तथा एव स्त्रीत्वमापन्नः तैः सह इति न संशयः चिन्ताविष्टः स राजर्षिः न जगाम गृहं ह्रिया विचचार बहिः तस्मात् वनदेशात् इतस्ततः इळा इति नाम सम्प्राप्तं स्त्रीत्वे तेन महात्मना विचरन् तत्र सम्प्राप्तः बुधः सोमसुतः युवा स्त्रीभिः परिवृतां तां तु दृष्ट्वा कान्तां मनोरमां हावभावकलायुक्तां चकमे भगवान् बुधः सापि तं चकमे कान्तां बुधं सोमसुतं पतिं संयोगः तत्र सञ्जातः तयोः प्रेम्णा परस्परं स तस्यां जनयामास पुरूरवसम् आत्मजं इलायां सोमपुत्रस्तु चक्रवर्तिनम् उत्तमं सा प्रसूत सुतं बाला चिन्ताविष्टावने स्थिता सस्मार स्वकुल आचार्यं वसिष्ठं मुनिसत्तमं सः तदा अस्य दशां दृष्ट्वा सुद्युम्नस्य कृपान्वितः आतोषयन् महादेवं शङ्करं लोकशङ्करं तस्मै स भगवान् तुष्टः प्रददौ वाञ्छितं वरं वसिष्ठः प्रार्थयामास पुंसत्वं राज्ञः प्रियस्य च शङ्करस्तु निजां वाचं वृथां कुर्वन् उवाचः मासं पुमांस्तु भविता मासं स्त्री भूपतिः किल इत्थं प्राप्य वरं राजा जगाम स्वगृहं पुनः चक्रे राज्यं च धर्मात्मा वसिष्ठस्यापि अनुग्रहात् स्त्रीत्वे तिष्ठति हर्म्येषु पुंस्त्वे राज्यं प्रशास्ति च प्रजाः तस्मिन् समुद्विग्नाः न अभ्यनन्दन् महीपतिं काले तु यौवनं प्राप्तः पुत्रः पुरूरवाः तथा प्रतिष्ठां नृपतिः तस्मै दत्त्वा राज्यं वनं ययौ गत्वा तस्मिन् वने रम्ये नानाद्रुमसमाकुले नारदात् मन्त्रमासाद्य नवाक्षरम् अनुत्तमं जजापमन्त्रम् अत्यर्थं प्रेमपूरितमानसः परितुष्टा तदा देवी स गुणा तारिणी शिवा सिंहारूढा स्थिता च अग्रे दिव्यरूपा मनोरमा वारुणीपानसम्मता मदा गूर्रितलोचना दृष्ट्वा तां दिव्यरूपां च प्रेम आकुलितलोचनः प्रणम्य शिरसा प्रीत्या तुष्टाव जगदम्बिकां इळा उवाच दिव्यं च ते भगवति प्रतितं स्वरूपं दृष्टं मया सकललोकहित अनुरूपं वन्दे त्वदङ्घ्रिकमलं सुरसङ्गयसेव्यं कामप्रदं जननि चापि विमुक्तिदं च को वेति ते अम्ब भुवि मर्त्य तनुः निकामम् मुह्यन्ति यत्र मुनयश्च सुराश्च सर्वे ऐश्वर्यमेतदखिलं कृपणे दयां च दृष्ट्वा एव देवी सकलं किल विस्मयो मे शम्भुः हरिः कमलजः मघवारविश्य वित्तेश वह्निवरुणाः पवनश्च सोमः जानन्ति नैव वसवः अपि हि ते प्रभावं बुद्ध्येत् कथं तव गुणान् अगुणः मनुष्य जानाति विष्णुः आमितद्युतिः अम्ब साक्षात् त्वां सात्विकीं
उददिजां सकलार्थदां च कः राजसीं हरम् उमां किल तामसीं त्वां वेद अम्बिके न तु पुनः खलु निर्गुणां त्वां क्व अहं सुमन्दमतिः अप्रतिमप्रभावः क्व अयं तव निपुणः मयि सुप्रसादः जाने भवानि चरितं करुणासमेतं यत्सेवकांश दयसे त्वयि भावयुक्तान् वृत्तः त्वया हरिः असौ वनजेशयापि नैव आचरति अपि मुदं मधुसूदनश्च पादौ तवादिपुरुषः किल पावकेन कृत्वा करोति च करेण शुभौ पवित्रौ वाञ्छति अहो हरिः अशोक इव अतिकामम् पादाहितं प्रमुदितः पुरुषः पुराणः तां त्वं करोषि ऋषिता प्रणतं च पादे दृष्ट्वा पतिं सकलदेवनुतं स्मर आर्तं वक्षस्थले वससि देवि सदैव तस्य पर्यङ्कवत्सु चरिते विपुले अतिशान्ते सौदामिनीव सुगने सुविभूषिते च किं तेन वाहनमसौ जगदीश्वरो अपि त्वं चेजहासि मधुसूदनमम्बकोपात् नैव अर्चितो अपि स भवेत् किल शक्तिहीनः प्रत्यक्षमेव पुरुषं स्वजनाः त्यजन्ति शान्तं श्रिया उञ्जितम् अतीव गुणैः वियुक्तं ब्रह्मादयः सुरगणाः न तु किं युवत्यः ये त्वत्पादाम्बुजम् अहर्निशम् आश्रयन्ति मन्ये त्वया एव विहिताः खलु ते पुमांसः किं वर्णयामि तव शक्तिम् अनन्तवीर्ये तं न अपुमान् न च पुमान् इति मे विकल्पः या कासि देवी सगुणा ननु निर्गुणा वा तं त्वां नमामि सततं किल भावयुक्तः वाञ्छामि भक्तिमचलां त्वयि मातरं तो सूत उवाच इति स्तुत्वा महीपालः जगाम शरणं तदा परितुष्टा ददौ देवी तत्र सायुज्यमात्मने सुद्युम्नः तु ततः प्राप पदं परमकं स्थिरं तस्या देव्याः प्रसादेन मुनीनामपि सुदुर्लभम् इति श्रीमद्भागवते महापुराणे अष्टादशसाहस्र्यां संहितायां प्रथमस्कन्धे सुद्युम्नस्तुतिर्नाम 12 जगदम्बार्पणमस्तु। अथ 13 सूत उवाच सुद्युम्ने तु दिवं याते राज्यं चक्रे पुरोरवाः सगुणश्च स्वरूपश्च प्रजारञ्जनतत्परः प्रतिष्ठाने पुरे रम्ये राज्यं सर्वनमस्कृतं चकार सर्वधर्मज्ञः प्रजारक्षणतत्परः मन्त्रः सुगुप्तः तस्य आसीत् परत्र अभिज्ञता तथा सदा एव उत्साहशक्तिश्च प्रभुशक्तिः तथा उत्तमा सामधानादयः सर्वे वशगाः तस्य भूपतेः वर्णाश्रमान् स्वधर्मस्थान् कुर्वन् राज्यं शशासः यज्ञांश विविधां चक्रे स राजा बहुदक्षिणान् धनानि च पवित्राणि ददौ अथ नराधिपः तस्य रूपगुण औदार्य शील द्रविण विक्रमान् श्रुत्वा ऊर्वशी वशीभूता चकमेतं नराधिपं ब्रह्मशाप अभितप्ता सा मानुषं लोकम् आस्थिता गुणिनं तं नृपं मत्वा वरयामास मानिनी समयं च ईदृशं कृत्वा स्थिता तत्र वराङ्गना एतौ उरणकौ राजन्यस्तौ रक्षस्व मानद घृतं मे भक्षणं नित्यं न अन्यत्किञ्चन नृप अशनं न ईक्षे त्वां च महाराज नग्नम् अन्यत्र मैथुनात् भाषाबन्धस्थो अयं राजन् यदि भग्नः भविष्यति तदा त्यक्त्वा गमिष्यामि सत्यमेतद्ब्रवीमि अहम् अङ्गीकृतं च तद्राज्ञा कामिन्या भाषितं तु यत् स्थिता भाषणबन्धेन शाप अनुग्रहकाम्यया रेमे तदा स भूपालः लीनः वर्षगणान् बहून् धर्म कर्मादिकं त्यक्त्वा च ऊर्वश्या मदमोहितः एकचित्तः तु सञ्जातः तन्मनस्कः महीपतिः न शशाक तया हीनः क्षणमपि अतिमोहितः एवं वर्षगण अन्ते तु स्वर्गस्थः पाकशासनः ऊर्वशीं न आगतां दृष्ट्वा गन्धर्वान् आह देवराट् ऊर्वशीम् आनयद्वं भोः
गन्धर्वाः सर्व एव हि हत्वा उरणौ गृहात्तस्य भूपतेः समये किल ऊर्वशीरहितं स्थानं मदीयं न अतिशोभते येन केनापि उपायेन ताम् आनयत कामिनीमित्युक्ताः ते अथ गन्धर्वाः विश्वावसु पुरोगमाः ततो गत्वा महागाढे तमसि प्रत्युपस्थिते जगृहु तौ उरणौ देवाः रममाणं विलोक्य तं चक्रन्दतुः तदा तौ तु क्रियमाणौ विहाय सा ऊर्वशी तदुपाकर्ण्य क्रन्दितं सुतयोः इव कुपिता उवाच राजानं समयो अयं कृता मया नष्टाहं तव विश्वासात् हृतौ चोरैः मम उरणौ राजन् पुत्रसमो एतौ त्वं किं शेषे स्त्रिया मम समः हतास्मि अहं कुनाथेन नपुंसा वीरमानिना उरणौ मे गतौ च अद्य सदा प्राणप्रियौ मम एवं विलप्यमानां तां दृष्ट्वा राजा विमोहितः नग्न एव ययोतोर्णं पृष्ठतः पृथ्वीपतिः विद्युत्प्रकाशिता तत्र गन्धर्वैः नृपवेश्मनि नग्नभूतः तया दृष्टः भूपतिः गन्तुकामया त्यक्त्वा उरणौ गता सर्वे गन्धर्वाः पार्थिवः नग्नौ जग्राह तौ श्रान्तौ जगाम स्वगृहं प्रति तदा ऊर्वशीं गतां दृष्ट्वा विललाप अधिदुःखितः नग्नं वीक्ष्य पतिं नारी गता सा वरवर्णिनी क्रन्दन् स देशदेशेषु बभ्राम नृपतिः स्वयं तच्चित्तः विह्वलः शोचन् विवशः काममोहितः भ्रमन् वै सकलां पृथ्वीं कुरुक्षेत्रे ददर्शतां दृष्ट्वा संहृष्टवदनः प्राह सूक्तं नृपोत्तमः जाये तिष्ठ घोरे न त्यक्तुमर्हसि मां त्वन्मनसं कान्तं वशगं चापि अनागसं स देहो अयं पतति अत्र देवी दूरं हृतः त्वया खादन्ति येन मृगाः काकाः त्वया त्यक्तं वरोरु यत् एवं विलपमानं तं राजानं प्राह च ऊर्वशी दुःखितं कृपणं श्रान्तं कामार्थं विवशं वृषम् ऊर्वशी उवाच मूर्खोऽसि नृपशार्दूल ज्ञानं कुत्र गतं तव क्वापि सख्यं न च स्त्रीणां मृगाणाम् इव पार्थिव न विश्वासः हि कर्तव्यः स्त्रीषु चौरेषु पार्थिवैः गृहं गच्छ सुखं भुङ्क्ष्व मा विषादे मनःकृताः इत्येवं बोधितः राजा न विवेद अतिमोहितः दुःखं च परमं प्राप्तः स्वैरिणी स्नेहयन्त्रितः सूत उवाच इति सर्वं समाख्यातम् ऊर्वशी चरितं महत् वेदे विस्तरितं च एतत् संक्षेपात् कथितं मया इति श्रीमद्देवी भागवते महापुराणे अष्टादशसाहस्र्यां संहितायां प्रथमस्कन्धे पुरूरवस ऊर्वश्याश्च चरित्रवर्णनं नाम त्रयोदशोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ चतुर्दशोऽध्यायः। सूत उवाच दृष्ट्वा तामसितापाङ्गीं व्यासचिन्तापरो अभवत् किं करोमि न मे योग्या देवकन्या इयम् अप्सराः एवं चिन्त्यमानं तो दृष्ट्वा व्यासं तदा अप्सराः भयभीता हि सञ्जाता शापं मा विसृजेत् अयं सा कृत्वा तशुकीरूपं निर्गता भयविह्वला कृष्णस्थो विस्मयं प्राप्तः विहङ्गीं तां विलोकयन् कामस्थो देहे व्यासस्य दर्शनादेव सङ्गतः मनो अतिविस्मितं जातं सर्वगात्रेषु विस्मितः स तु धैर्येण मखता निगृह्णन् मानसं मुनिः न शशाक नियन्तुं च स व्यासः प्रसृतं मनः बहुशः गृह्यमाणं च घृताच्या मोहितं मनः भावित्वात् नैव विधृतं व्यासस्य अमिततेजसः मन्थनं कुर्वतः तस्य मुनेः अग्निचिकीर्षया अरण्यामेव सहसा तस्य शुक्रम् अथ अपतत् सः अविचिन्त्य तथापातं ममन्थ अरणिमेव च तस्मात् शुकः समुद्भूतः व्यास आकृतिमनोहरः विस्मयं जनयन् बालकः सञ्जातः तद् अरण्यजः यथा अध्वरे समिद्धः अग्निः भाति हव्येन दीप्तिमान् व्यासस्थो सुतम् आलोक्य विस्मयं परमं गतः किम् एतदिति सञ्चिन्त्य वरदानात् शिवस्य वै तेजोरूपी शुकः जातः अपि अरणीगर्भसम्भवः द्वितीयः अग्निरिव अत्यर्थं दीप्यमानः स्वतेजसा विलोकयामास तदा व्यासः तु मुदितं सुतं दिव्येन तेजसा युक्तं गार्हपत्यम् इव अपरं गङ्गान्तः स्नापयामास समागत्य गिरेः तदा पुष्पवृष्टिस्थो कात् जाता
शिशोः उपरि तापसाः जातकर्मादिकं चक्रे व्यासः तस्य महात्मनः देवदुन्दुभयः नेदुः ननृतुश्च अप्सरोगणाः जगुः गन्धर्वपतयः मुदिताः ते दिदृक्षवः विश्वावसुः नारदश्च तुम्बुरुः शुकसम्भवे तुष्टुवुः मुदिताः सर्वे देवाः विद्याधराः तथा दृष्ट्वा व्याससुतं दिव्यम् अरणीगर्भसम्भवम् अन्तरिक्षात् पपात उर्व्यां दण्डः कृष्णाजिनं शुभं कमण्डलुः तथा दिव्यः शुकस्य अर्थे द्विजोतमाः सद्यः स ववृदे बालः जातमात्रः अतिदीप्तिमान् तस्य उपनयनं चक्रे व्यासः विद्याविधानवित् उत्पन्नमात्रं तं वेदाः स रहस्याः स सङ्ग्रहाः उपतस्तुः महात्मानं यथा अस्य पितरं तथा यतः दृष्टं शुकीरूपं घृताच्याः सम्भवे तदा शुक इति नाम पुत्रस्य चकार मुनिसत्तमः बृहस्पतिम् उपाध्यायं कृत्वा व्याससुतः तदा व्रतानि ब्रह्मचर्यस्य चकार विधिपूर्वकं सो अधीत्य निखिलान् वेदान् स रहस्यान् स संग्रहान् धर्मशास्त्राणि सर्वाणि कृत्वा गुरुकुले शुकः गुरवे दक्षिणां दत्त्वा समावृत्तः मुनिः तदा आजगाम पितुकोपाश्रं कृष्णद्वैपायनस्य च दृष्ट्वा व्यासः शुकं प्राप्तं प्रेम्णा उत्थाय सः सम्भ्रमः आलिलिङ्गमुहुः दिग्घ्राणं मूर्ध्नि तस्य चकारः पप्रच कुशलं व्यासः तथा च अध्ययनं शुचिः आश्वास्य स्थापयामास शुकं तत्र आश्रमे शुभे धारकर्म ततो व्यासः शुकस्य पर्यचिन्तयत् कन्या मुनिसुतां कान्ताम् अपृच्छत् अतिवेगवान् शुकं प्राह सुतं व्यासः वेदः अधीतः त्वया अनघ धर्मशास्त्राणि सर्वाणि कुरु भार्या महामते गार्हस्थ्यं च समासाद्य यज देवान् पितॄनथ ऋणात् मोचय मां पुत्र प्राप्य धारान् मनोरमान् अपुत्रस्य गतिः नास्ति स्वर्गः नैव च तस्मात् पुत्र महाभाग कुरुष्व अद्य गृहाश्रमं कृत्वा गृहाश्रमं पुत्र सुखिनं कुरु मां शुक आशा मे महती पुत्र पूरयस्व महामते तपः तप्त्वा महाघोरं प्राप्तो अस्मि त्वम् अयोनिजः देवरूपी महाप्राज्ञः पाहि मां पितरं शुक सूत उवाच इति वादिनम् अभ्यासे प्राप्तः प्राह शुकः तदा विरक्तः सो अतिरिक्तं तं साक्षात् पितरम् आत्मनः शुक उवाच किं त्वं वदसि धर्मज्ञ वेदव्यास महामते तत्त्वेन शादीद् विशिष्यं मां त्वद् आज्ञां करवाणि अलं व्यास उवाच त्वदर्थे तपः तप्तं मया पुत्र शतं समाः प्राप्तः त्वं च अतिदुःखेन शिवस्य आराधनेन च ददामि तव वित्तं तु प्रार्थयित्वा अथ भूपतिं सुखं भुङ्क्ष्व महाप्राज्ञ प्राप्य यवनमुत्तमं शुक उवाच किं सुखं मानुषे लोके ब्रूहि तात निरामयं दुःखविद्धं सुखं प्राज्ञाः न वदन्ति सुखं किल स्त्रियं कृत्वा महाभाग भवामि तद् वशानुगः सुखं किं परतन्त्रस्य स्त्रीजितस्य विशेषतः कदाचिदपि मुच्येत लोककाष्ठादि यन्त्रितः पुत्रधारैः निबद्धः तो न विमुच्येत् कर्हिचित् बिण्मूत्र संभवः देहः नारीणां तन्मयः तथा कः प्रीतिं तत्र विप्रेन्द्र विबुधः कर्तुमिच्छति अयो निजो अहं विप्रश्ये योनौ मे कीदृशी मतिः न वाञ्छामि अहम् अग्रे अपि योनौ इव सम उद्भवं विट्सुखं किमु वाञ्छामि त्यक्त्वा आत्मसुखम् अद्भुतम् आत्मा रामश्च भूयोऽपि न भवति अतिलोलुपः प्रथमं पठिता वेदा मया विस्तारिताश्च ते हिंसामयाः ते पठिताः कर्ममार्गप्रवर्तकाः बृहस्पतिः गुरुः प्राप्तः सोऽपि मग्नः गृहार्णवे अविद्याग्रस्तहृदयः कथं तारयितुं क्षमः रोगग्रस्तः यथा वैद्यः चिकित्सकः तदा गुरुः मुमुक्षोः मे गृहस्थः अयं विडम्बना कृत्वा प्रणामं गुरवे तत्समीपम् उपागतः त्राहि मां तत्त्वबोधेन भीतं संसारसर्पतः संसारे अस्मिन् महाघोरे भ्रमणं नभचक्रवत् न च विश्रमणं क्वापि सूर्यस्य इव दिवानिशि किं सुखं तात संसारे निज तत्त्वविचारणात् मूढानां सुखबुद्धिस्तु विट्सु कीटसुखं यथा अधीत्य वेदशास्त्राणि संसारे रागिणश्च ये तेभ्यः परो न मूर्खो अस्ति स धर्माः अश्वसूकरैः मानुष्यं दुर्लभं प्राप्य वेदशास्त्राणि अधीत्य च बध्यते यदि संसारे को विमुच्येत मानवः न अतः परं लोके क्वचित्
आश्चर्यम् अद्भुतं पुत्रदार गृह आसक्तः पण्डितः परिगीयते न बाध्यते संसारे नरः मायागुणैः त्रिभिः स विद्वान् स च मेधावी शास्त्रपारं गतो हि सः किं वृथा अध्ययनेन अत्र दृढबन्धकरेण च पठितव्यं तदा एव आशु मोचयेत् भवबन्धनात् गृह्णाति पुरुषं यस्मात् गृहं तेन प्रकीर्तितं क्व सुखं बन्धन आघारे तेन भीतो अस्मि अहं पितः ये अबुदाः मन्दमतयः विधिना मुषिताश्च ये ते प्राप्य मानुषं जन्म पुनर्बन्धं विशन्ति उत व्यास उवाच न गृहं बन्धन आगारं बन्धने न च कारणं मनसा यः विनिर्मुक्तः गृहस्थौ अपि विमुच्यते न्याय आगतधनः कुर्वन् वेदोक्तं विधिवत्क्रमात् गृहस्थौ अपि विमुच्येत श्राद्धकृत् सत्यवाक् शुचिः ब्रह्मचारी यतिश्चैव वानप्रस्थः व्रतस्थितः गृहस्थं समुपासन्ते मध्याह्न अतिक्रमे सदा श्रद्धया च अन्नदानेन वाचा सूनृतया तथा उपकुर्वन्ति धर्मस्थाः गृहाश्रमनिवासिनः गृहाश्रमात् परः धर्म न दृष्टः न च वैश्रुतः वसिष्ठादिभिः आचार्यैः ज्ञानिभिः सम् उपासितः किम् असाध्यं महाभाग वेदोक्तानि च कुर्वतः स्वर्गं मोक्षं च तत् सज्जन्म यद्यत् वाञ्छति तद्भवेत् आश्रमात् आश्रमं गच्छेत् इति धर्मविदः विदुः तस्मात् अग्निं समाधाय कुरु कर्माणि अतन्द्रितः देवान् पितॄन् मनुष्यां च सन्तर्प्य विधिवत्सुतः पुत्रम् उत्पाद्य धर्मज्ञ संयोज्य च गृहाश्रमे त्यक्त्वा गृहं वनं गत्वा कर्ता असि व्रतमुत्तमं वानप्रस्थाश्रमं कृत्वा सन्यासं च ततः परम् इन्द्रियाणि महाभाग मादकानि सुनिश्चितम् उदारस्य दुरन्तानि पञ्च एव मनसा सह तस्मादारान् प्रकुर्वीत तज्जयाय महामते वार्धके तप आतिष्ठेत इति शास्त्र उदितं वचः विश्वामित्रः महाभागः तपः कृत्वा दुश्चरं 3 वर्षसहस्राणि निराहारः जितेन्द्रियः मोहितश्च तेजा वने मेनकया स्थितः शकुन्तला समुत्पन्ना पुत्री तद् वीर्यजा शुभा दृष्ट्वा दाशसुतां कालीं पिता मम पराशरः कामबाण अर्दितः कन्यां तां जग्राह उटुपे स्थितः ब्रह्मापि स्वसुतां दृष्ट्वा पञ्चबाणप्रपीडितः धावमानश्च रुद्रेण मूर्छितश्च निवारितः तस्मात् त्वमपि कल्याण कुरु मे वचनं हितं कुलजां कन्यकां वृत्वा वेदमार्गं समाश्रय इति श्रीमद्देवी भागवते महापुराणे 18सहस्रां संहितायां प्रथमस्कन्धे व्यासेन गृहस्थधर्मवर्णनं नाम 14दशोऽध्यायः सर्वं जगदम्बार्पणमस्तु। अथ 15दशोऽध्यायः श्रीशुक उवाच न अहं गृहं करिष्यामि दुःखदं सर्वदा पितः वागुरा सदृशं नित्यं बन्धनं सर्वदेहिनां धनचिन्तातुराणां हि क्व सुखं तात दृश्यते स्वजनैः खलु पीड्यन्ते निर्धनाः लोलुपा जनाः इन्द्रोऽपि न सुखी तादृक् यादृशः भिक्षुः निःस्पृहः को अन्यः स्यादिह संसारे त्रिलोकी विभवे सति तपन्तं तापसं दृष्ट्वा मघवा दुःखितो अभवत् विघ्नान् बहुविधानस्य करोति च दिवस्पतिः ब्रह्मापि न सुखी विष्णुः लक्ष्मीं प्राप्य मनोरमां खेदं प्राप्नोति सततं संग्रामैः असुरैः सह करोति विपुलान् यत्नान् तपश्चरति दुश्चरं रमापतिः अपि श्रीमान् कस्य अस्ति विपुलं सुखं शङ्करोऽपि सदा दुःखी भवति एव च वेद्मि अहं तपश्चर्यां प्रकुर्वाणः दैत्ययुद्धकरः सदा कदाचित् न सुखी शेते धनवानपि लोलुपः निर्धनः तु कथं तात सुखं प्राप्नोति मानवः जानन्नपि महाभाग पुत्रं वा वीर्यसम्भवं नियोक्ष्यसि महाघोरे संसारे दुःखदे सदा जन्मदुःखं जरादुःखं दुःखं च मरणे तथा गर्भवासे पुनर्दुःखं विष्टामूत्रमये पितः तस्माद् अतिशयं दुःखं तृणालोभसमुद्भवं याञ्छायां परमं दुःखं मरणादपि मानद प्रतिग्रहधनाः विप्राः न बुद्धिबलजीविनाः जीवनाः पर आशा परमं दुःखं मरणं च दिने दिने पठित्वा सकलान् वेदान् शास्त्राणि च समन्ततः गत्वा च धनिनां कार्या स्तुतिः सर्वात्मना बुधैः ये एक उदरस्य का चिन्ता पत्रमूलफलादिभिः येन एकेन अपि उपायेन सन्तुष्टया च प्रपूर्यते भार्या पुत्राः तथा पौत्राः कुटुम्बे विपुले सति पुराणार्थे महद्दुःखं क्व सुखं पितः अद्भुतम्
योगशास्त्रं वद मम ज्ञानशास्त्रं सुखाकरं कर्मकाण्डे अखिले तात न रमे अहं कदाचन वद कर्मक्षय उपायं प्रारब्धं सञ्चितं तदा वर्तमानं यथा नश्येत् त्रिविधं कर्ममूलजं जलूका इव सदा नारी रुधिरं पिबति इति वै मूर्खः तु न विजानाति मोहितः भावचेष्टितैः भोगैः वीर्यं धनं पूर्णं मनः कुटिलभाषिणैः कान्ताहरति सर्वस्वं कः स्तेनः तादृशो अपरः निद्रासुखविनाशार्थं मूर्खः तु दारसंग्रहं करोति वञ्चितः दात्रा दुःखाय न सुखाय च सूत उवाच एवं विधानि वाक्यानि श्रुत्वा व्यासः शुकस्य च सम्प्राप महतीं चिन्तां किं करोमि इति असंशयं तस्य शुश्रूः अश्रूणि लोचना दुःखजानि च लोचनाथ दुःखजानि च वेपतुश्च शरीरे अभूत् ग्लानिं प्राप मनस्तथा शोचन्तं पितरं दृष्ट्वा दीनं शोकपरिप्लुतम् उवाच पितरं व्यासं विस्मया उत्फुल्ललोचनः अहो मायाबलं च उग्रं यन्मोहयति पण्डितं वेदान्तस्य च कर्तारं सर्वज्ञं वेदसंहितं न जाने का च सा माया किं स्वित् सा अतीव दुष्करा या मोहयति विद्वांसं व्यासं सत्यवती सुतं पुराणानां च वक्ता च निर्माता भारतस्य च विभागकर्ता वेदानां सः अपि मोहम् उपागतः तां यामि शरणं देवीं या मोहयति वै जगत् ब्रह्मा विष्णु हरादींश्च कथा अन्येषां च कीदृशी कोऽपि अस्ति त्रिषु लोकेषु यो न मुह्यति मायया यन्मोहं गमिताः पूर्वे ब्रह्म विष्णुहरादयः अहोबलम् अहोवीर्यं देव्या खलु विनिर्मितं मायया एव वशं नीतः सर्वज्ञ ईश्वरः प्रभुः विष्णु अंशसम्भवः व्यास इति पौराणिकाः जगुः सः अपि मोहार्णवे मग्नः भग्नपोतो वणिक् यथा अश्रुपातं करोति अद्य विवशः प्राकृतो यथा अहो मायाबलं च एतत् दुस्त्यजं पण्डितैः अपि को अयं को अहं कथं च इह कीदृशो अयं भ्रमः किल पञ्चभूतात्मके देहे पिता पुत्र इति वासना बलिष्ठा खलु माया इयं मायिनामपि मोहिनी यया अभिभूतः कृष्ण अपि करोति रोदनं द्विजः सूत उवाच तां नत्वा मनसा देवीं सर्वकारणकारिणां जननीं सर्वदेवानां ब्रह्मादीनां तथा ईश्वरीं पितरं प्राह दीनं तं शोकार्णव परिप्लुतम् अरणीसम्भवः व्यासं हेतुमत् वचनं शुभं पाराशर्य महाभाग सर्वेषां बोधदः स्वयं किं शोकं कुरुषे स्वामिन् यथा अज्ञः प्राकृतो नरः अद्य अहं तव पुत्रो अस्मि न जाने पूर्वजन्मनि को अहं कः त्वं महाभाग विभ्रमो अयं महात्मनि कुरु धैर्यं प्रबुद्ध्यस्व मा विषादे मनकृताः मोहजालम् इमं मत्वा मुञ्च शोकं महामते क्षुधा निवृत्तिः भक्ष्येण न पुत्रदर्शनेन च पिपासा जलपानेन याति नैव आत्मज ईक्षणात् घ्राणं सुखं सुगन्धेन कर्णजं श्रवणेन च स्त्रीसुखं तु स्त्रियानूनं पुत्रो अहं किं करोमि ते अजीगर्तेन पुत्रः अपि हरिश्चन्द्राय बुभुजे पशुकामाय यज्ञार्थे दत्तः मौल्येन सर्वथा सुखानां साधनं द्रव्यं धनात् सुखसमुच्चयः धनम् अर्जय लोभश्चेत् पुत्रो अहं किं करोमि अहं मां प्रबोधय बुद्ध्वा त्वं देवज्ञः असि महामते यथा मुच्छेयम् अत्यन्तं गर्भवासभयात्मुने दुर्लभं मानुषं जन्म कर्मभूमौ इह अनग तत्रापि ब्राह्मणत्वं वै दुर्लभं च उत्तमे कुले बद्धो अहम् इति मे बुद्धिः न अपसर्पति चित्ततः संसारवासनाजाले निविष्टा वृद्धिगामिनी सूत उवाच इत्युक्तः तु तदा व्यासः पुत्रेण अमितबुद्धिना प्रत्युवाच शुकं शान्तं चतुर्थाश्रम मानसं व्यास उवाच पठ पुत्र महाभाग मया भागवतं कृतं शुभं न च अतिविस्तीर्णं पुराणं ब्रह्मसंहितं स्कन्धा 12 तत्र एव पञ्चलक्षणसंयुतं सर्वेषां च पुराणानां भूषणं मम सम्मतं सदसज्ञानविज्ञानं श्रुतमात्रेण जायते येन
भागवतेन इह तत्पठ त्वं महामते वटपत्रशयानाय विष्णवे बालरूपिणे केन अस्मि बालभावेन निर्मितो अहं चिदात्मना किमर्थं केन द्रव्येण कथं जानामि च अखिलम् इत्येवं चिन्त्यमानाय मुकुन्दाय महात्मने श्लोक अर्धेन तया प्रोक्तं भगवत्या अखिल अर्थदं सर्वं खलु इदम् एव अहं न अन्यदस्ति सनातनं तद्वचः विष्णुना पूर्वं संविज्ञातं मनस्यपि केन उक्ता वागियं सत्या चिन्तयामास चेतसा कथं वेद्मे प्रवक्तारं स्त्रीपुंसौ वा नपुंसकम् इति चिन्ता प्रपन्नेन धृतं भागवतं हृदि पुनः पुनः कृत उच्चारः तस्मिन्नेव हस्तचेतसा वटपत्रे शयानः सन् अभूत चिन्ता समन्वितः तदा शान्ता भगवती प्रादुरास चतुर्भुजा शङ्खचक्रगदा पद्मवरा युधधरा विशिवा दिव्य अंबरधरा देवी दिव्यभूषणभूषिता संयुता सदृशीभिश्च सखीभिः स्वविभूतिभिः प्रादुर्बभूव तस्य अग्रे विष्णोः अमिततेजसः मन्दहास्यं प्रयुञ्जाना महालक्ष्मीः शुभानना सूत उवाच तां तदा संस्थितां दृष्ट्वा हृदये कमलेक्षणः विस्मितः सलिले तस्मिन् निराधारां मनोरमां रतिः भूतिः तथा बुद्धिर्मतिः कीर्तिः स्मृतिर्धृतिः श्रद्धा मेधा स्वदा स्वाहा क्षुधा निद्रा दयागतिः तुष्टिः पुष्टिः क्षमा लज्जा जृम्बा तन्द्रा च शक्तयः संस्थिताः सर्वतः पार्श्वे महादेव्याः पृथक् पृथक् वर आयुधधरा सर्वाः नानाभूषणभूषिताः मंदारमाला आकुलिताः मुक्ताहारविराजिताः तां दृष्ट्वा ताः च संवीक्ष्य तस्मिन् एकार्णवे जले विस्मयाविष्टहृदयः संबभूव जनार्दनः चिन्तयामास सर्वात्मा दृष्टमाया अतिविस्मितः कुतो भूताः स्त्रियः सर्वाः कुतो अहं वटतल्पकः अस्मिन् एकार्णवे घोरे न्यग्रोध कथम् उत्थितः केन अहं स्थापितो अस्मि अत्र शिशुं कृत्वा शुभाकृतिं मम इयं जननी न वा माया वा कापि दुर्घटा दर्शनं केनचित् तु अद्य दत्तं वा केन हेतुना किं मया च अत्र वक्तव्यं गन्तव्यं वा न वा क्वचित् मौनम् आस्थाय तिष्ठेयं बालभावात् अतन्द्रितः इति श्रीमद्भागवते महापुराणे अष्टादशसहस्रां संहितायां प्रथमस्कन्धे शुकवैराग्यवर्णनं नाम पञ्चदशोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ षोडशोऽध्यायः। व्यास उवाच दृष्ट्वा तं विस्मितं देवं शयानं वटपत्रके उवाच सस्मितं वाक्यं विष्णो किं विस्मितो हि असि महाशक्त्याः प्रभावेण त्वं मां विस्मृतवान् पुरा प्रभवे प्रलये जाते भूत्वा पुनः पुनः निर्गुणा सा पराशक्तिः स गुणः त्वं तथापि अहं सात्विकी किल या शक्तिः तां शक्तिं विद्धि मामिकाम् त्वन्नाभि कमलात् ब्रह्मा भविष्यति प्रजापतिः स कर्ता सर्वलोकस्य रजो गुणसमन्वितः स तदा तप आस्थाय प्राप्य शक्तिम् अनुत्तमां रजसा रक्तवर्णां च करिष्यति जगत्त्रयं सगुणान् पञ्चभूतांश्च समुत्पाद्य महामतिः इन्द्रियाणि ईशांश्च मनःपूर्वान् समन्ततः करिष्यति ततः सर्गं तेन कर्ता च उच्यते विश्वस्य अस्य महाभाग त्वं वै पालयिता तथा तद्ब्रुवोः मध्ये देशाच्च क्रोधात् रुद्रः भविष्यति तपः कृत्वा महाघोरं प्राप्य शक्तिं तु तामसीं कल्पान्ते सोऽपि संहर्ता भविष्यति महामते तेन अहं त्वाम् उपायाता सात्विकीं त्वम् अवेहि मां स्थास्या अहं त्वत्समीपस्था तदा अहं मधुसूदन हृदये ते कृत आवासा भवामि सततं किल। विष्णुरुवाच श्लोकस्य अर्धं मया पूर्वं श्रुतं देवी स्फुटाक्षरं तत् केन उक्तं वरारोहे रहस्यं परमं शिवं तन्मे ब्रूहि वरारोहे संशयो अयं वरानने निर्धनो हि यथा द्रव्यं तत् स्मरामि पुनः पुनः। व्यास उवाच विष्णोः तद्वचनं श्रुत्वा महालक्ष्मीः स्मित आनना उवाच परया प्रीत्या वचनं चारुहासिनी। महालक्ष्मीरुवाच शृणु शौरे वचो मह्यं सगुणा अहं चतुर्भुजा मां जानासि न जानासि निर्गुणं सगुणालयाम्
त्वं जानीहि महाभाग तया तत् प्रकटीकृतं पुण्यं भागवतं विद्धि वेदसारं शुभावहं कृपां च महतीं मन्ये देव्याः शत्रुनिषूदन यया प्रोक्तं परं गुह्यं हिताय तव सुव्रत रक्षणीयं सदा चित्ते न विस्मार्यं कदाचन सारं हि सर्वशास्त्राणां महाविद्याप्रकाशितं न अतः परं वेदितव्यं वर्तते भुवनत्रये प्रियो असि खलु देव्याः त्वं तेन ते व्याहृतं वचः व्यास उवाच इति श्रुत्वा वचः देव्याः महालक्ष्म्याः चतुर्भुजः ददार हृदये नित्यं मत्वा मन्त्रमनुत्तमं कालेन केता तत्र तन्नाभिकमल उद्भवः ब्रह्मा दैत्यभयात् त्रस्तः जगाम शरणं हरेः ततः कृत्वा महायुद्धं कृत्वा तौ मधुकैडभौ जजाप भगवान् विष्णुः श्लोक अर्धं विशद अक्षरं जपन्दं वासुदेवं च दृष्ट्वा देवः प्रजापतिः पप्रच परमप्रीतः कञ्जजः कमलापतिं किं त्वं जपसि देवेश त्वत्तः कोऽपि अधिको अस्ति वै यत्स्मृता पुण्डरीका च प्रीतो असि जगदीश्वर हरिरुवाच मयि त्वयि या शक्तिः क्रियाकारणलक्षणा विचारय महाभाग या सा भगवती शिवा यस्य आधारे जगत्सर्वं तिष्ठति अत्र महार्णवे स आकारा या महाशक्तिः अमेया न च सनातनी यथा विसृज्यते विश्वं जगत् एतत् चराचरं सा एषा प्रसन्ना वरदा नृणां भवति मुक्तये सा विद्या परमा मुक्तेः हेतुर्भूता सनातनी संसारबन्धुहेतुश्च सा एव सर्वेश्वरेश्वरी अहं त्वम् अखिलं विश्वं तस्याः चित्शक्तिसम्भवं विद्धि ब्रह्मन् न सन्देहः कर्तव्यः सर्वदा अनग श्लोक अर्धेन तया प्रोक्तं तद्वै भागवतं किल विस्तरो भविता तस्य द्वापर आदौ युगे तदा व्यास उवाच ब्रह्मणा संगृहीतं च विष्णोः तु नाभिपङ्कजे नारदाय च तेन उक्तं पुत्राय अमितबुद्धये नारदेन तथा मह्यं दत्तं हि मुनिना पुरा मया कृतमिदं पूर्णं 12 स्कन्धविस्तरं तत्पटस्व महाभाग पुराणं ब्रह्मसंहितं पञ्चलक्षणयुक्तं च देव्याः चरितमुत्तमं तत्त्वज्ञानरसोपेतं सर्वेषाम् उत्तमोत्तमं धर्मशास्त्रसमं पुण्यं वेदार्थेन उपब्रह्मितं वृत्रासुरवधोपेतं नाना आख्यानकथायुतं ब्रह्मविद्यानिदानं तु संसार अर्णवतारकं गृहाण त्वं महाभाग योग्यो असि मतिमत्तरः पुण्यं भागवतं नाम पुराणं पुरुषर्षभ 18 सहस्राणां श्लोकानां कुरु संग्रहं अज्ञाननाशनं दिव्यं ज्ञानभास्करबोधकं सुखदं शान्तिदं धन्यं दीर्घ आयुष्करं शिवं शृण्वतां पठतां च इदं पुत्रपौत्र विवर्धनं शिष्यो अयं मम धर्मात्मा लोमहर्षण संभवः पठिष्यति त्वया सार्धं पुराणीं संहितां शुभां सूत उवाच इत्युक्तं तेन पुत्राय मह्यं च कथितं किल मया गृहीतं तत्सर्वं पुराणं च अतिविस्तरं शुकः अधीत्य पुराणं तु स्थितः व्यास आश्रमे शुभे न लेभे शर्म धर्मात्मा ब्रह्मात्मज इव अपरः एकान्तसेवी विकलः न शून्य इव लक्ष्य स शून्य इव लक्ष्यते न अत्यन्तभोजन आसक्तः न उपवासरतः तथा चिन्ताविष्टं शुकं दृष्ट्वा व्यासः प्राहसुतं प्रति किं पुत्र चिन्त्यते नित्यं कस्मात् व्यग्रह अस्ति मानद आस्से ध्यानपरः नित्यं ऋणग्रस्त इव अदनः का चिन्ता वर्तते पुत्र मयि ताते तु तिष्ठति सुखं भुङ्क्ष्व यदा कामं मुञ्च शोकं मनोगतं ज्ञानं चिन्तय शास्त्रोक्तं विज्ञाने च मतिं कुरु न चेत् मनसि ते शान्तिर्हि वचसा मम सुव्रत गच्छत्वं मिथिलां पुत्र पालितां जनकेन स ते मोहं महाभाग नाशयिष्यति भूपतिः जनकः नाम धर्मात्मा विदेहः सत्यसागरः तं गत्वा नृपतिं पुत्र सन्देहं स्वं निवर्तय वर्णाश्रमाणां धर्मान् त्वं पृच्छ पुत्र यथा ततं जीवन्मुक्तः स राजर्षिः ब्रह्मज्ञानमतिः शुचिः तथ्यवक्ता अतिशान्तश्च योगी योगप्रियः सदा सूत उवाच तच्छ्रुत्वा वचनं तस्य व्यासस्य अमिततेजसः प्रत्युवाच महातेजाः शुकश्च अरणिसम्भवः धम्बो अयं किल धर्मात्मन् भाति चित्ते मम अधुना जीवन्मुक्तः विदेहश्च राज्यं शास्ति मुदान्वितः वन्द्यापुत्र इव आभाति राजा असौ जनकः पितः कुर्वन् राज्यं विदेहः किं सन्देहो अयं मम अद्भुतः द्रष्टुमिच्छामि अहं भूपं विदेहं नृपसत्तमं कथं तिष्ठति संसारे पद्मपत्रमिव अम्बसि सन्देहो अयं महान् तात विदेहे परिवर्तते मोक्षः किं वदतां श्रेष्ठ सौगतानाम् इव अपरः
कथं भुक्तम् अभुक्तं स्यात् अकृतं च कृतं कथं व्यवहारः कथं त्याज्यः इन्द्रियाणां महामते माता पुत्रः तथा भार्या भगिनी कुलटा तथा भेदाभेदः कथं न स्यात् यत् एतत् मुक्तता कथं कटुक्षारं तथा तीक्ष्णं कषायं मिष्टमेव च रसना यदि जानाति भुङ्क्ते भोगान् अनुत्तमान् शीतोष्णसुखदुःखादि परिज्ञानं यदा भवेत् मुक्तता कीदृशी तात सन्देहो अयमव अद्भुतः शत्रुमित्र परिज्ञानं वैरं प्रीतिकरं सदा व्यवहारे परे तिष्ठन् कथं न कुरुते नृपः क्षौरं च तापसं च वापि समानं मन्यते कथम् असमा यदि बुद्धिः स्यात् मुक्तता तर्हि कीदृशी दृष्टपूर्वा न मे कश्चित् जीवन्मुक्तश्च भूपतिः शङ्का इयं महती तात गृहे मुक्तः कथं नृपः दिदृक्षा महती जाता श्रुत्वा तं भूपतिं तदा विनिवृत्त्यर्थं गच्छामि मिथिलां प्रति इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्र्यां संहितायां प्रथमस्कन्धे शुकं प्रति व्यास उपदेशवर्णनं नाम षोडशोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ सप्तदशोऽध्यायः। सूत उवाच इत्युक्त्वा पितरं पुत्रः पादयोः पतितः शुकः बद्धाञ्जलिः उवाच इदं गन्तुकामः महामनाः अपृच्छेत्वा महाभाग ग्राह्यं ते वचनं मया विदेहान् द्रष्टुमिच्छामि पालितान् जनकेन तु विना दण्डं कथं राज्यं करोति जनकः किल धर्मे न वर्तते लोकः दण्डश्चेत् न भवेत् यदि धर्मस्य कारणं दण्डः मनु आदि प्रहितः सदा स कथं वर्तते तात संशयो अयं महान् मम माता तु इयं वन्द्या तद्वत् भाति विचेष्टितं पृच्छामि त्वा महाभाग गच्छामि च परन्तपः। सूत उवाच तं दृष्ट्वा गन्तुकामं च शुकं सत्यवती सुतः आलिङ्ग्य उवाच पुत्रं तं ज्ञानिनं निःस्पृहं दृढं। व्यास उवाच स्वस्ति अस्तु शुक दीर्घायुर्भव पुत्रमहामते सत्यां वाचं प्रदत्त्वा मे गच्छ तात यथा सुखम् आगन्तव्यं पुनर्गत्वा मम आश्रमम् अनुत्तमं न कुत्रापि च गन्तव्यं त्वया पुत्र कथञ्चन सुखं जीवामि पुत्र अहं दृष्ट्वा ते मुखमङ्गजम् अपश्यन् दुःखम् आप्नोमि प्राणः त्वम् असि मे सुत दृष्ट्वा त्वं जनकं पुत्र सन्देहं विनिवर्त्य च अत्र आगत्य सुखं तिष्ठ वेद अध्ययन तत्परः। सूत उवाच इत्युक्तः स अभिवाद्य आर्यं कृत्वा चैव प्रदक्षिणं चलितः तरसा अतीव धनुर्मुक्तशरो यथा सम्पश्यन् विविधान् देशान् लोकांश्च वित्तधर्मिणः वनानि पादपांश्चैव क्षेत्राणि फलितानि च तापसान् तप्यमानांश्च याजकान् दीक्षया अन्वितान् योगाभ्यासरतान् योगी वानप्रस्थान् वनौकसः शैवान् पाशुपतांश्चैव सौरान् शाक्तांश्च वैष्णवान् वीक्ष्य नानाविधान् धर्मान् जगाम अतिस्मयन् मुनिः। वर्षद्वयेन मेरुं च समुल्लङ्घ्य महामतिः हिमाचलं च वर्षेण जगाम मिथिलां प्रति प्रविष्टः। मिथिलां मध्ये पश्यन् सर्वऋद्धिम् उत्तमां प्रजाश्च सुखिताः सर्वाः सदाचाराः सुसंस्थिताः क्षत्रानिवारितः तत्र कः त्वम् अत्र समागतः किं ते कार्यं वदस्व इति पृष्टः तेन न च अब्रवीत् निःसृत्य नगरद्वारात् स्थितः स्थाणुरिव अचलः विस्मितः अतिहसन् तस्थौ वचो न उवाच किंचन प्रतिहार उवाच ब्रूहि मूको असि किं ब्रह्मन् कमर्थं त्वमिह आगतः चलनं न विना कार्यं न भवेत् इति मे मतिः राज आज्ञया प्रवेष्टव्यं नगरे अस्मिन् सदा द्विज अज्ञातकुलशीलस्य प्रवेशो न अत्र सर्वथा तेजस्वी भासि नूनं त्वं ब्राह्मणो वेदवित्तमः कुलं कार्यं च मे ब्रूहि यथा इष्टं गच्छमानद। शुक उवाच यदर्थमागतो अस्मि अत्र तत्प्राप्तं वचनात् तव विदेहनगरं द्रष्टुं प्रवेशो यत्र दुर्लभः मोहो अयं मम दुर्बुद्धेः समुल्लङ्घ्य गिरिद्वयं राजानं द्रष्टुकामो अहं पर्यटन समुपागतः वञ्चितो अहं स्वयं पित्रा दूषणं कस्य दीयते
भ्रामितो अहं महाभाग कर्मण अवामहीतले धन आशा पुरुषस्य इह परिभ्रमणकारणं सामे नास्ति तथापि अत्र सम्प्राप्तो अस्मि भ्रमात् किल निराशस्य सुखं नित्यं यदि मोहेन मज्जति निराशो अहं महाभाग मग्नः अस्मिन् मोहसागरे क्व मेरुः मिथिला क्व इयं पद्भ्यां च समुपागतः परिश्रमफलं किं मे वञ्चितः विधिना किल प्रारब्धं किल भोक्तव्यं शुभं वापि अथवा अशुभम् उद्यमः तद्वशे नित्यं कारयति एव सर्वथा न तीर्थं न च वेदो अत्र यदर्थम् इह मे श्रमः अप्रवेशः पुरे जातः विदेहः नाम भूपतिः इत्युक्त्वा वीरराम आशो मौनीभूत इव स्थितः ज्ञातो हि प्रतिहारेण ज्ञानी कश्चित् द्विजोत्तमः सामपूर्वम् उवाच असौ तं छत्ता संस्थितं मुनिं गच्छ भो यत्र ते कार्यं यथेष्टं द्विजसत्तम अपराधो मम ब्रह्मन् यन्निवारितवान् अहं तच्छन्तव्यं महाभाग विमुक्तानां क्षमाफलं ये शुक उवाच किं ते अत्र दूषणं छत्तः परतन्त्रो असि सर्वदा प्रभुकार्यं प्रकर्तव्यं सेवकेन यथा उचितं न भूपदूषणं च अत्र यद् अहं रक्षितः त्वया चोर शत्रु परिज्ञानं कर्तव्यं सर्वथा बुधैः मम एव सर्वथा दोषः यदहं समुपागतः गमनं परगेहे यत् लघुतायाश्च कारणं प्रतिहार उवाच किं सुखं द्विज किं दुःखं किं कार्यं शुभम् इच्छता कः शत्रुः हितकर्ता कः ब्रूहि सर्वं मम अद्य वै शुक उवाच द्वैविध्यं सर्वलोकेषु सर्वत्र द्विविधः जनः रोगी चैव रागी चैव विरागी च तयोः चित्तं द्विधा पुनः विरागी त्रिविधः कामं ज्ञातः अज्ञातश्च मध्यमः रागी च द्विविधः प्रोक्तः मूर्खश्च चतुरः तथा चातुर्यं द्विविधं प्रोक्तं शास्त्रजं मतिजं तथा मतिः तु द्विधा लोके युक्ता अयुक्ता इति सर्वथा प्रतिहार उवाच यदुक्तं भवता विद्वन् न अर्थज्ञः अहं द्विजोत्तम तत्सर्वं विस्तरेण अद्य यथार्थं वद सत्तम शुक उवाच रागो यस्य अस्ति संसारे स रागी इति उच्यते ध्रुवम् दुःखं बहुविधं तस्य सुखं च विविधं पुनः धनं प्राप्य सुतान् दारान् मानं च विजयं तथा तत्प्राप्य महद्दुःखं भवति एव क्षणे क्षणे कार्यः तस्य सुख उपायः कर्तव्यं सुखसाधनं तस्य अरातिः स विज्ञेयः सुख विघ्नं करोति यः सुख उत्पादयिता मित्रं रागयुक्तस्य सर्वदा चतुरः नैव मुह्येत मूर्खः सर्वत्र मुह्यति विरक्तस्य आत्मरक्तस्य सुखम् एकान्तसेवनम् आत्म अनुचिन्तनं चैव वेदान्तस्य च चिन्तनं दुःखं तदेतत् सर्वं हि संसारकथनादिकं शत्रवः बहवः तस्य विज्ञस्य शुभमिच्छतः कामक्रोधप्रमादश्च शत्रवः विविधाः स्मृताः बन्धुः सन्तोष एव अस्य न अन्यो अस्ति भुवनत्रये सूत उवाच तच्छ्रुत्वा वचनं तस्य मत्वा तं ज्ञानिनं द्विजं क्षत्ता प्रवेशयामास कक्षां च अतिमनोरमां नगरं वीक्षमाणः सन् त्रैविध्य जनसङ्कुलं नाना विपणि द्रव्याढ्यं क्रय विक्रयकारकं रागद्वेषयुतं कामलोभ मोह आकुलं तथा विवदत्सु जनाकीर्णं वसुपूर्णं महत्तरं पश्यन् स त्रिविधान् लोकान् प्रासरत् राजमन्दिरं प्राप्तः परम तेजस्वी द्वितीय इव भास्करः निवारितश्च तत्रैव प्रतिहारेण काष्ठवत् तत्रैव च स्थितः द्वारि मोक्षमेव अनुचिन्तयन् छायायामातपे चैव समदर्शी महातपाः ध्यानं कृत्वा तथा एकान्ते स्थितः स्थाणुरिव अचरः तं मुहूर्तादुपागत्य राज्ञः अमात्यः कृताञ्जलिः प्रावेशयत् ततः कक्षां द्वितीयां राजवेश्मनः तत्र दिव्यं मनोरम्यं पुष्पितं दिव्यपादपं तद्वनं दर्शयित्वा तु कृत्वा च अतिथिसत्क्रियां वारमुख्याः स्त्रियः तत्र राजसेवापरायणाः गीतवादित्रकुशलाः कामशास्त्रविशारदाः ताः आदिश्य च सेवार्थं शुकस्य मुनिसत्तमः
मन्त्रिसत्तमः निर्गतः सदनात् तस्मात् व्यासपुत्रः स्थितः तथा पूजितः परया भक्त्या ताभिः स्त्रीभिः यथाविधि देशकाल उपपन्नेन नाना अन्नेन अतितोषितः ततो अन्तःपुरवासिन्यः तस्य अन्तःपुरकाननं रम्यं सन्दर्शयामासुः अङ्गनाः काममोहिताः स युवा रूपवान् कान्तः मृदुभाषी मनोरमः दृष्ट्वा ताः मुमुहुः सर्वाः तं च काममिव अपरं जितेन्द्रियं मुनिं मत्वा सर्वाः पर्यचरन् तदा आरणेयस्थो शुद्धात्मा मातृभावम् अकल्पयत् आत्मा रामः जितक्रोधः न हृष्यति न तप्यति पश्यन्तासां विकारांश्च स्वस्थ एव च तस्तिवान् तस्मै शय्यां सुरम्यां च ददुः नार्यः सुसंस्कृताम् परार्घ्य आस्तरणोपेतां नाना उपस्करसंवृतां स कृत्वा पादशौचं च कुशपाणिः अतन्द्रितः उपास्य पश्चिमां सन्ध्यां ध्यानमेव अन्वपद्यत यामम् एकं स्थितः ध्याने सुश्वाप तदनन्तरं सुप्त्वा यामद्वयं तत्र चोद च उदतिष्ठत् ततः शुकः पाश्चात्यं यामिनीयामं ध्यानमेव अन्वपद्यत स्नात्वा प्रातः क्रिया कृत्वा पुनः आस्ते समाहितः इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्र्यां संहितायां प्रथमस्कन्धे शुकस्य राजमन्दिरप्रवेशवर्णनं नाम सप्तदशोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ अष्टादशोऽध्यायः। सूत उवाच श्रुत्वा तमागतं राजा मन्त्रिभिः सहितः शुचिः पुरोहितं कृत्वा गुरुपुत्रं समभ्यगात् कृत्वा अर्हणं नृपः सम्यक् दत्त आसनमुत्तमं पप्रच्छ कुशलं गां च विनिवेद्य पयस्विनी स च तां नृपपूजां वै प्रत्यगृह्णात् यथाविधि पप्रच्छ कुशलं राज्ञे स्वं निवेद्य निरामयं कृत्वा कुशलसम्प्रश्नम् उपविष्टं सुखासने शुकं व्याससुतं शान्तं पर्यपृच्छत् पार्थिवः किं निमित्तं महाभाग निःस्पृहस्य च मां प्रति जातं हि आगमनं ब्रूहि कार्यं तन्मुनिसत्तम। शुकोवाच व्यासेन उक्तः महाराज कुरु दारपरिग्रहं सर्वेषाम् आश्रमाणां च गृहस्थाश्रम उत्तमः मया न अङ्गीकृतं वाक्यं मत्वा बन्धं गुरोः अपि न बन्धो अस्ति इति तेन उक्तः न अहं तत् कृतवान् पुनः इति सन्दिग्धमनसं मत्वा स मुनिसत्तमः उवाच वचनं तथ्यं मिथिलां गच्छ माशुचः याज्यः अस्ति जनकः तत्र जीवन्मुक्तः नराधिपः विदेहः लोकविदितः पाति राज्यम् अकण्टकं कुर्वन् राज्यं तथा राजा मायापाशैः न बध्यते त्वं विवेशी कथं पुत्र वनवृत्तिः परन्तप पश्य तं नृपशार्दूलं त्यज मोहं मनोगतं कुरु दारान् महाभाग पृच्छ वा भूपतिं च तं सन्देहं ते मनोजातं कथयिष्यति पार्थिवः तच्छ्रुत्वा वचनं तस्य मां येहि तरसा सुतः सम्प्राप्तो अहं महाराज त्वत्पुरे च आज्ञया मोक्षकामो अस्मि राजेन्द्र ब्रूहि कृत्य मम अनग तपस्तीर्थ व्रत इज्याश्च स्वाध्यायः तीर्थसेवनं ज्ञानं वा वद राजेन्द्र मोक्षं प्रति च कारणं। जनक उवाच शृणु विप्रेण कर्तव्य मोक्षमार्ग आश्रितेन यत् उपनीतः वसेत् आदौ वेद अभ्यासाय वैगुरौ अधीत्य वेदान्तान् दत्वा च गुरुदक्षिणां समावृतस्तु गार्हस्थ्ये स दारः निवसेत् मुनिः न्यायवृत्तिस्तु सन्तोषी निराशी गतकल्मषः अग्निहोत्रादिकर्माणि कुर्वाणः सत्यवाक्शुचिः पुत्रं पौत्रं सम् आसाद्य वानप्रस्थाश्रमे वसेत् तपसा षड् रिपून् जित्वा भार्यां पुत्रे निवेश्य च सर्व अग्नीन् यथा न्यायम् आत्मनि आरोप्य धर्मवित् वसेत् तुर्याश्रमे श्रान्तः शुद्धे वैराग्यसम्भवे विरक्तस्य अधिकारो अस्ति सन्यासे न अन्यथा क्वचित् वेदवाक्यम् इदं तथ्यं न अन्यथा इति मतिर्मम। शुक 48 वै संस्काराः वेदबोधिताः 40 गृहस्थस्य प्रोक्ताः तत्र महात्मभिः 8 च मुक्तिकामस्य प्रोक्ताः शम दम आदयः आश्रमात् आश्रमं गच्छेत् इति शिष्ट अनुशासनं। शुकोवाच उत्पन्ने हृदि वैराग्ये ज्ञानविज्ञानसम्भवे अवश्यमेव वस्तव्यम् आश्रमेषु वनेषु वा। जनक उवाच इंद्रियाणि बलिष्ठानि न नियुक्तानि मानद अपक्वस्य
प्रकुर्वन्ति विकारान् तान् न एकशः भोजन इच्छां सुख इच्छां च शय्या इच्छाम् आत्मजस्य च यति भूत्वा कथं कुर्यात् विकारे उपस्थिते दुर्जनं वासनाजालं न शान्तिम् उपयाति वै अतः तत् शमनार्थाय क्रमेण च परित्यजेत् ऊर्ध्वं सुप्तः पतति एव न शयानः पतति अधः परिभ्रष्टः न मार्गं लभते पुनः यथा पिपीलिका मूलात् शाखायाम् अधिरोहति शनैः फलं याति सुखेन पदगामिनी विहङ्गः तरसा याति विघ्नशङ्कामुदस्य वै श्रान्तः भवति विश्रम्य सुखं याति पिपीलिका मनस्तु प्रबलं कामम् अजेयम् अकृतात्मभिः अतः क्रमेण जेतव्यम् आश्रम अनुक्रमेण च गृहस्थाश्रम संस्थः अपि शान्तः सुमतिः आत्मवान् न च हृष्येत् न च तपेत लाभालाभे समो भवेत् विहतं कर्म कुर्वाणः त्यजन् चिन्ता अन्वितं च यत् आत्मलाभेन सन्तुष्टः मुच्यते न अत्र संशयः पश्य अहं राज्यसंस्थो अपि जीवन्मुक्तः यथा अनग विचरामि यथा कामं न मे किञ्चित् प्रजायते भुञ्जानः विविधान् भोगान् कुर्वन् कार्याणि अनेकशः भविष्यामि यथाहं त्वं तथा मुक्तः भव अनग कथ्यते खलु यद् दृश्यम् अदृश्यं बध्यते कुतः दृश्यानि पञ्चभूतानि गुणाः तेषां तथा पुनः आत्मा गम्यः अनुमानेन प्रत्यक्षः न कदाचन स कथं बध्यते ब्रह्मन् निर्विकारः निरञ्जनः मनस्तु सुखदुःखानां महतां कारणं द्विज जाते तु निर्मले हि अस्मिन् सर्वं भवति निर्मलं भ्रमन् सर्वेषु तीर्थेषु स्नात्वा पुनः निर्मलं च मनः यावत् तावत् सर्वं निरर्थकं न देहो न च जीवात्मा न इन्द्रियाणि परन्तप मन एव मनुष्याणां कारणं बन्धमोक्षयोः शुद्धः मुक्तः सदा एव आत्मा न वै बध्येत कर्हिचित् बन्धमोक्षौ मनस्संस्थौ तस्मिन् शान्ते प्रशाम्यति शत्रो मित्र उदासीनः भेदाः सर्वे मनोगताः एकात्मत्वे कथं भेदः संभवेत् द्वैतदर्शनात् जीवः ब्रह्मः सदा एव अहं न अत्र कार्याविचारणा भेदबुद्धिः तु संसारे वर्तमाना प्रवर्तते अविद्या इयं महाभाग विद्या च एतत् निवर्तनं विद्या अविद्या अविद्ये च विज्ञेये सर्वदा एव विचक्षणैः विना आतपं हि छायायाः ज्ञायते च कथं सुखम् अविद्या विना तद्वत् कथं विद्यां च वेति वै गुणागुणेषु वर्तन्ते भूतानि च तथैव च इन्द्रियाणि इन्द्रियार्थेषु कः दोषः तत्र च आत्मनः मर्यादा सर्वरक्षार्थं कृता वेदेषु सर्वशः अन्यथा धर्मनाशः स्यात् सौगतानाम् इव अनघ धर्मनाशे विनष्टः स्यात् वर्ण आचारः अतिवर्तितः अतः वेदप्रतिष्ठेन मार्गेण गच्छतां शुभं शुकोवाच सन्देहो वर्तते राजन् न निवर्तति मे क्वचित् भवता कथितं यत् शृण्वतः मे नराधिप वेदधर्मेषु हिंसा स्यात् अधर्मबहुला हि सा कथं मुक्तिप्रदः धर्मः वेदोक्तः बत भूपते प्रत्यक्षेण तु अनाचारः सोमपानं नराधिप पशूनां हिंसनं तद्वत् भक्षणं च आमिषस्य च सौत्रामणौ तथा प्रोक्तः प्रत्यक्षेण सुराग्रहः द्यूतक्रीडा तथा प्रोक्ता व्रतानि विविधानि च श्रूयते स्म पुरा हि आसीत् शशबिन्दुः नृपोत्तम यज्वा धर्मपरः नित्यं वदान्यः सत्यसागरः गोप्ता च धर्मसेतूनां शास्ता च उत्पतगामिनां यज्ञाश्च वीताः तेन बहवः भूरिदक्षिणाः चर्मणां पर्वतः जातः विन्ध्याचलसमपुनः मेघ प्लवनात् जाता नदी चर्मण्वती शुभा सोऽपि राजा दिवं यातः कीर्तिः अस्य अचला भुवि एवं धर्मेषु वेदेषु न मे बुद्धिः प्रवर्तते स्त्रीसङ्गेन सदा भोगे सुखमाप्नोति मानवः अलाभे दुःखम् अत्यन्तं जीवन्मुक्तः कथं भवेत् जनक उवाच हिंसा यज्ञेषु प्रत्यक्षा सा अहिंसा परिकीर्तिता उपाधियोगतः हिंसा न अन्यथा इति विनिर्णयः
यथा च इन्धनसंयोगात् अग्नौ धूमः प्रवर्तते तद्वियोगात् तथा तस्मिन् निर्धूमत्वं विभाति वै अहिंसां च तथा विद्धि वेदोक्तं मुनिसत्तम रागिणां सापि हिंसा एव निःस्पृहाणां न स मता अरागेण च यत्कर्म तथा अहङ्कारवर्जितम् आकृतं वेदविद्वांसः प्रवदन्ति मनीषिणः गृहस्थानां तु हिंसा एव या यज्ञे द्विजसत्तम अरागेण च यत्कर्म तथा अहङ्कारवर्जितं सा अहिंसा एव महाभाग मुमुक्षूणां जितात्पराम् इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रां संहितायां प्रथमस्कन्धे शुकाय जनक उपदेशवर्णनं नाम अष्टादशोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अत एकोनविंशोऽध्यायः। शुक उवाच सन्देहो अयं महाराज वर्तते हृदये मम माया मध्ये वर्तमानः स कथं निःस्पृहो भवेत् शास्त्रज्ञानं च सम्प्राप्य नित्य अनित्यविचारणं त्यजते न मनोमोहं स कथं मुच्यते नरः अन्तर्गतं तमः चेतुं शास्त्रात् बोधो हि न क्षमः यदा न नश्यति तमः कृतया दीपवार्तया अद्रोहः सर्वभूतेषु कर्तव्यः सर्वदा बुधैः स कथं राजदशार्दूल गृहस्थस्य भवेत्तथा वित्त ऐषणा न तेषान्ता तथा राज्यसुख ऐषणा जयैषणा च संग्रामे जीवन्मुक्तः कथं भवेः चौरेषु चौरबुद्धिस्तु साधुबुद्धिस्तु स्थापसे स्वापरत्वं तवापि अस्ति विदेहः त्वं कथं नृप कटुतीक्ष्ण कषाय आम्लरस अन्वेत्सि शुभ अशुभान् शुभेषु रमते चित्तं न अशुभेषु तथा नृप जाग्रत्स्वप्न सुषुप्तिश्च तव राजन् भवन्ति हि अस्वस्थास्तु यथा कालं तुरीयातु कथं नृप पदाति अश्वरथ इवाश्च सर्वे वै वशगाः मम स्वामी अहं चैव सर्वेषां मन्यसे त्वं न मन्यसे मिष्टम् अस्सि सदा राजन् मुदितः विमनाः तथा मालायां च तथा सर्पे समदृक्वा नृपोत्तम विमुक्तः तु भवेत् राजन् समलोष्टाश्मकाञ्चनः एकात्मबुद्धिः सर्वत्र हृतकृत् सर्वजन्तुषु न मे अद्य रमते चित्तं गृहदारादिषु क्वचित् एकाकी निःस्पृहः अत्यर्थं चरेयम् इति मे मतिः निस्सङ्गः निर्ममः शान्तः पत्रमूलफल अशनः मृगवत् विचरिष्यामि निर्द्वन्द्वः निष्परिग्रहः किं मे गृहेण वित्तेन भार्यया च सुरूपया विरागमनसः कामं गुण अतीतस्य पार्थिव चिन्त्यसे विविधाकारं नानारागसमाकुलं दम्भो अयं किल ते भाति विमुक्तो अस्मि इति भाषसे कदाचित् शत्रुजा चिन्ता धनजा च कदाचित् सैन्यजा चिन्ता निश्चिन्तः असि कदा नृप वैकानसाः ये मुनयः मित आहाराः जितव्रताः ते अपि मुह्यन्ति संसारे जानन्तो अपि हि असत्यतां तव वंशसमुत्थानां विदेहाः इति भूपते कुटिलं नाम जानीहि न अन्यथा इति कदाचन विद्याधरः यदा मूर्खः जन्म अन्धः तु दिवाकरः लक्ष्मीधरः दरिद्रश्च नाम तेषां निरर्थकम् तव वंश उद्भवा ये श्रुताः पूर्वे मया नृपाः विदेहा इति विख्याताः नामतः कर्मतो न ते निमि नाम अभवत् राजा पूर्वं तव कुले नृप यज्ञार्थं स तु राजर्षिः वसिष्ठं स्वगुरुं मुनिं निमन्त्रयामास तदा तम् उवाच नृपं मुनिः निमन्त्रितो अस्मि यज्ञार्थं देवेन्द्रेण अधुना किल कृत्वा तस्य मकं पूर्णं करिष्यामि तवापि वै तावत् कुरुष्व राजेन्द्र सम्भारं तु शनैः इत्युक्त्वा निर्ययसो अथ महेन्द्र यजने मुनिः निमिः अन्यं गुरुं कृत्वा चकार मकमुत्तमं तच्छ्रुत्वा कुपितः अत्यर्थं वसिष्ठः नृपतिं पुनः शशाप च पततु अद्य देहः ते गुरुलोपक राजापि तं शशाप अथ तवापि च पततु अयम् अन्योन्यशापात् पतितौ तौ एव च मया श्रुतम्
विदेहेन च राजेन्द्र कथं शब्दः गुरुः स्वयं विनोद इव मे चित्ते विभाति नृपसत्तम। जनक उवाच सत्यमुक्तं त्वया न अत्र मिथ्या किञ्चित् इदं मतं तथापि शृणु विप्रेन्द्र गुरुः मम सुपूजितः। पितुः सङ्गं परित्यज्य त्वं वनं गन्तुमिच्छसि मृगैः सह सुसम्बन्धः भविता तेन संशयः महाभूतानि सर्वत्र निस्सङ्गः क्व भविष्यसि आहारार्थं सदा चिन्ता निश्चिन्तः स्याः कथं मुने दण्ड अजिनकृता चिन्ता यथा तव वने अपि च तथैव राज्यचिन्ता मे चिन्तयानस्य वा न वा विकल्प उपहतः त्वं वै दूरदेशम् उपागतः न मे विकल्पसन्देहः निर्विकल्पो अस्मि सर्वथा सुखं स्वपिमि विप्र अहं सुखं भुञ्जामि सर्वथा न बद्धो अस्मि इति बुद्ध्या अहं सदा एव सुखी मुने त्वं तु दुःखी सदा एव असि बद्धः अहमिति शङ्कया इति शङ्कां परित्यज्य सुखी भव समाहितः देहो अयं मम बन्धो अयं न मम इति च मुक्तता तथा धनं गृहं राज्यं न मम इति च निश्चयः। सूत उवाच तच्छ्रुत्वा वचनं तस्य शुकः प्रीतमना अभवत् आपृच्छ्य तं जगाम आशु व्यासस्य आश्रमम् उत्तमम् आगच्छन्तं सुतं दृष्ट्वा व्यासः अपि सुखमाप्तवान् आलिङ्ग्य आघ्राय मूर्धानं वप्रच कुशलं पुनः स्थितः तत्र आश्रमे रम्ये पितुः पार्श्वे समाहितः वेद अध्ययनसम्पन्नः सर्वशास्त्रविशारदः जनकस्य दशां दृष्ट्वा राज्यस्तस्य महात्मनः न निर्वृत्तिं परां प्राप्य पितुः आश्रम संस्थितः पितॄणां सुभगा कन्या पीवरी नाम सुंदरी शुकः चकार पत्नीं तां योगमार्ग स्थितो अपि हि स तस्यां जनयामास पुत्रान् चतुर एव हि कृष्णं गौरप्रभं चैव भूरिं देवश्रुतं तथा कन्यां कीर्तिं समुत्पाद्य व्यासपुत्रः प्रतापवान् ददौ विभ्राजपुत्राय तु अणुहाय महात्मने अणुगस्य सुतः श्रीमान् ब्रह्मदत्तः प्रतापवान् ब्रह्मज्ञः पृथिवीपालः शुककन्या समुद्भवः कालेन कियता तत्र नारदस्य उपदेशतः ज्ञानं परमकं प्राप्य योगमार्गम् अनुत्तमं पुत्रे राज्यं निधाय अथ गतः बदरिकाश्रमं मायाबीज उपदेशेन तस्य ज्ञानं निरर्गलम् नारदस्य प्रसादेन जातं सद्यः विमुक्तिदं कैलासशिखरे रम्ये त्यक्त्वा सङ्गं पितुः शुकः ध्यानमास्ताय विपुलं स्थितः सङ्गः पराङ्मुखः उत्पपात गिरेः शृङ्गात् सिद्धिं च परमां गतः आकाशगः महातेजाः वीरराज यथा रविः गिरेः शृङ्गं द्विधा जातं शुकस्य उत्पतने तथा उत्पाता बहवः जाताः शुकश्च आकाशगः अभवत् अन्तरिक्षे यथा वायुः स्तूयमानः सुरश्रिभिः तेजसा अतिविराजन् वै द्वितीय इव भास्करः व्यासः तु विरह आक्रान्तः क्रन्दन् पुत्र इति च असकृत् गिरेः शृङ्गे गतः तत्र शुकः यत्र स्थितो अभवत् क्रन्दमानं तदा दीनं व्यासं मत्वा श्रमाकुलं सर्वभूतगतः साक्षी प्रतिशब्दम् अदात्तदा तत्र अद्यापि गिरेः शृङ्गे प्रतिशब्दस्फुटो अभवत् रुदन्तं तं समालक्ष्य व्यासं शोकसमन्वितं पुत्र इति भाषन्तं विरहेण परिप्लुतं शिवः तत्र समागत्य पाराशर्यम् अबोधयत् व्यास शोकं मा कुरु त्वं पुत्रः ते योगवित्तमः परमां गतिम् आपन्नः दुर्लभं च अकृतात्मभिः तस्य शोकः न कर्तव्यः त्वया शोकं विजानता कीर्तितः ते विपुला जाता तेन पुत्रेण च अनग व्यास उवाच न शोकः याति देवेश किं करोमि जगत्पते अतृप्ते लोचने मे अद्य पुत्रदर्शनलालसे महादेव उवाच छायां द्रक्ष्यसि पुत्रस्य पार्श्वस्थां सुमनोहरां तां वीक्ष्य मुनिशार्दूल शोकं जहि परन्तप
सूत उवाच तदा ददर्श व्यासस्तु छायां पुत्रस्य सुप्रभां दत्त्वा वरं हरः तस्मै तत्रैव अन्तर्हिते महादेवे व्यासः स्व आश्रमम् अभ्यगात् शुकस्य विरहेणापि तप्तः परमदुःखितः। इति श्रीमद्देवी भागवते महापुराणे अष्टादशसाहस्र्यां संहितायां प्रथमस्कन्धे शुकस्य विवाहादिकार्यवर्णनं नाम 19विंशोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ विंशोऽध्यायः। ऋषय ऊचुः शुकः तु परमां सिद्धिम् आप्तवान् देवसत्तमः किं चकार ततो व्यासः तन्नः ब्रूहि सविस्तरं। सूत उवाच शिष्याः व्यासस्य ये अपि आसन् वेद अभ्यासपरायणाः आज्ञाम् आदाय ते सर्वे गताः पूर्वं महीतले। असितः देवलश्च वैशम्पायन एव च जैमिनिश्च सुमन्तुश्च गताः सर्वे तपोधनाः। तान् एतान् वीक्ष्य पुत्रं च लोक अन्तरितमपि उत व्यासः शोकसमाक्रान्तः गमनाय अकरोत्मतिं सस्मार मनसा व्यासः तां निषादसुतां शुभां मातरं जाह्नवीतीरे मुक्तां शोकसमन्वितां स्मृत्वा सत्यवतीं व्यासः त्यक्त्वा तं पर्वतोत्तमम् आजगाम महातेजा जन्मस्थानं स्वकं मुनिः द्वीपं प्राप्य अथ पप्रच्छ क्व गता सा वरानना। निषादः तं सम् आचख्युः दत्ता राज्ञे तु कन्यका। दाशराजो अपि सम्पूज्य व्यासं प्रीतिपुरस्सरं स्वागतेन अभिसत्कृत्य प्रोवाच विहित अञ्जलिः। दाशराज उवाच अद्य मे सफलं जन्म पावितं नः कुलं मुने देवानामपि दुर्दर्शं यज्जातं तव दर्शनं यदर्थम् आगतो असि त्वं तद्ब्रूहि द्विजसत्तम अपि दारा धनं पुत्राः त्वद् आयत्तम् इदं विभो। सरस्वत्याः तटे रम्ये चकार आश्रममण्डलं व्यासः तपः समायुक्तः तत्रैव आस समाहितः। सत्यवत्याः सुतौ जातौ शन्तनोः अमितद्युतेः मत्वा तौ भ्रातरौ व्यासः सुखम् आप वने स्थितः। चित्राङ्गदः प्रथमजः रूपवान् शत्रुतापनः बभूव नृपतेः पुत्रः सर्वलक्षणसंयुतः विचित्रवीर्यनाम असौ द्वितीयः समजायत सोऽपि सर्वगुणोपेतः शन्तनोः सुखवर्धनः। गाङ्गेयः प्रथमः तस्य महावीरः बलादिकः तथैव तौ सुतौ जातौ सत्यवत्या महाबलौ। शन्तनुः तान् सुतान् वीक्ष्य सर्वलक्षणसंयुतान् अवंसत अजय्यम् आत्मानं देवादीनं महामनाः। अथ कालेन कियता शन्तनुः कालपर्ययात् तथ्याज देहं धर्मात्मा देही जीर्णमिव अम्बरं। कालधर्म गते राज्ञी भीष्मः चक्रे विधानतः प्रेतकार्याणि सर्वाणि दानानि विविधानि च। चित्राङ्गदं ततो राज्ये स्थापयामास वीर्यवान् स्वयं न कृतवान् राज्यं तस्मात् देवव्रतः अभवत्। चित्राङ्गदस्तु वीर्येण प्रमत्तः परमदुःखदः बभूव बलवान् वीरः सत्यवती आत्मजः शुचिः। अत एकदा महाबाहुः सैन्येन महतावृतः प्रचचार वनोद्देशात् पश्यन् वध्यान् मृगान् रुरोन्। चित्राङ्गदस्तु गन्धर्वः दृष्ट्वा तं मार्गगं नृपम् उत्ततार अन्तिकं भूमेः विमानवरम् आस्थितः। तत्र अभूच्च महद्युद्धं तयोः सदृशवीर्ययोः कुरुक्षेत्रे महास्थाने 3 वर्षाणि तापसाः इन्द्रलोकम् अवाप आशु गन्धर्वेण हतोरणे। भीष्मः श्रुत्वा चकार आशु तस्य ऊर्ध्वदेहिकं तदा। गाङ्गेयः कृतशोकस्तु मन्त्रिभिः परिवारितः विचित्रवीर्यनामानं राज्येशं च चकारः। मन्त्रिभिः बोधिता पश्चात् गुरुभिश्च महात्मभिः स्वपुत्रं राज्यगं दृष्ट्वा पुत्रशोकहतापि च सत्यवती अतिसन्तुष्टा बभूव वरवर्णिनी। व्यासोऽपि भ्रातरं श्रुत्वा राजानं मुदितो अभवत्। यौवनं परमं प्राप्तः सत्यवत्याः सुतः शुभः चकार चिन्तां भीष्मः अपि विवाहार्थं कनीयसः। काशीराजसुताः तिस्रः सर्वलक्षणसंयुताः तेन राज्ञा विवाहार्थं स्थापिताश्च स्वयंवरे। राजानः राजपुत्राश्च समाहूताः सहस्रशः इच्छा स्वयंवरार्थं वै पूज्यमानाः समागताः। तत्र भीष्मः महातेजाः
ताः जहार बलेन वै निर्मत्य राजकं सर्वं रथेन एकेन वीर्यवान् स जित्वा पार्थिवान् सर्वान् ताः च आधाय महारथः बाहुवीर्येण तेजस्वी हि आससाद गजाह्वयं मातृवद् भगिनीवच्च पुत्रीवत् चिन्तयन् किल तिस्रः सम् आनयामास कन्यकाः वामलोचनाः सत्यवत्ते निवेद्य आशु द्विजान् आहूय सत्वरः दैवज्ञान् वेदविदुषः पर्यपृच्छत् शुभं दिनं कृत्वा विवाह संभारं यदा वै भ्रातरं निजं विचित्रवीर्यं धर्मिष्ठं विवाहयति ताः यदा तदा ज्येष्ठापि उवाच इदं कन्यका जाह्नवी सुतं लज्जमाना असितापाङ्गी तिसॄणां चारुलोचना गंगापुत्र कुरुश्रेष्ठ धर्मज्ञ कुलदीपक मया स्वयंवरे शाल्वः वृतो अस्ति मनसा नृपः वृता अहं तेन राज्ञा वै चित्ते प्रेमसमाकुले यथा योग्यं कुरुष्व अद्य कुलस्य अस्य परन्तप तेन अहं वृतपूर्वा अस्मि त्वं च धर्मभृतां वरः बलवान् असि गाङ्गेय यथा इच्छसि तथा कुरु सूत उवाच एवमुक्तः तया तत्र कन्यया कुरुनन्दनः अपृच्छत् ब्राह्मणान् वृद्धान् मातरं सचिवान् तथा सर्वेषामतमाज्ञाय गाङ्गेयः धर्मवित्तमः गच्छ इति कन्यकां प्राह यथा रुचिवरानने विसर्जिता अथ सातेन गता शाल्व निकेतनम् उवाच तं वरारोह राजानं मनसा ईप्सितं विनिर्मुक्तास्मि भीष्मेन त्वन्मनस्का इति धर्मतः आगतास्मि महाराज गृहाण अद्य करं मम धर्मपत्नी तव अत्यन्तं भवामि नृपसप्तम चिन्तितो असि मया पूर्वं त्वया अहं न अत्र संशयः शाल्व उवाच गृहीता त्वं वरारोहे भीष्मेन पश्यतो मम रथे संस्थापिता तेन न गृहीष्ये करं तव पर उच्छिष्टं च कः कन्यां गृह्णाति मतिमान् नरः अतो अहं न गृहीष्यामि त्यक्तां भीष्मेन मातृवत् रुदति विलपन्ति सा त्यक्ता तेन महात्मना पुनर्भीष्मं समागत्य रुदति च इदमब्रवीत् शाल्वः मुक्तां त्वया वीर न गृह्णाति गृहाण मां धर्मज्ञो असि महाभाग मरिष्यामि अन्यथा हि अहं भीष्म उवाच अन्यचित्तां कथं त्वां वै गृह्णामि वरवर्णिनि पितरं स्वं स्वरारोहे व्रज शीघ्रं निराकुला तथा उक्ता सा तु भीष्मेन जगाम वनमेव हि तपश्चकार विजने तीर्थे परमपावने द्वे भार्ये च अतिरूपाढ्ये तस्य राज्ञः बभूवतुः अम्बालिका च अम्बिका च काशीराज सुते शुभे राजा विचित्रवीर्यो असौ ताभ्यां सह महाबलः रेमे नानाविहारैश्च गृहे च उपवने तथा वर्षाणि तव नवराजेन्द्र कुर्वन् क्रीडां मनोरमां प्राप असौ मरणं भूयः गृहीतः राजयक्ष्मणा मृते पुत्रे अतिदुःखार्ता जाता सत्यवती तदा कारयामास पुत्रस्य प्रेतकार्याणि मन्त्रिभिः भीष्मम् आह तदा एकान्ते वचनं च अधिदुःखिता राज्यं कुरु महाभाग पितुः ते शन्तनोः सुत भ्रातुः भार्यां गृहाणत्वं वंशंश्च रक्षय यथा न नाशम् आयाति ययातेः वंशम् इति उत भीष्म उवाच प्रतिज्ञा मे श्रुता मातः पितृर्थे या मया कृता न अहं राज्यं करिष्यामि न च अहं दारसङ्ग्रहं सूत उवाच तदा चिन्तातुरा जाता कथं वंशो भवेत् इति न आलसात् हि सुखं मह्यं समुत्पन्ने हि अराजके गाङ्गेयः ताम् उवाच इदं मा चिन्तां कुरु भामिनि पुत्रं विचित्रवीर्यस्य क्षेत्रजं च उपपादय कुलीनं द्विजमाहूय वध्वा सह नियोजय न अत्र दोषो अस्ति वेदे अपि कुलरक्षाविदौ किल पौत्रं च एवं समुत्पाद्य राज्यं देहि शुचिस्मिते अहं च पालयिष्यामि तस्य शासनमेव हि तच्छ्रुत्वा वचनं तस्य कानीनं स्वसुतं मुनिं जगाम मनसा व्यासं द्वैपायनम् अकल्मषं स्मृतमात्रः ततो व्यासः आजगाम स तापसः कृत्वा प्रणामं मात्रे अथ संस्थितः दीप्तिमान् मुनिः भीष्मेन पूजितः कामं सत्यवत्या च मानितः तस्थौ तत्र महातेजाः विदूमः अग्निरिव अपरः तमुवाच मुनिं माता पुत्रम् उत्पादय अधुना क्षेत्रे विचित्रवीर्यस्य सुन्दरं तव वीर्यजं श्वासः श्रुत्वा वचो मातुः आप्तवाक्यम् अमन्यथ
ओम इति उक्त्वा स्थितस्तत्र ऋतुकालम् अचिन्तयत्। अम्बिका च यदा स्नाता नारी ऋतुमती तदा सङ्गं प्राप्य मुनेः पुत्रम् असूत अन्धं महाबलं जन्म अन्धं च सुतं वीक्ष्य दुःखिता सत्यवती अपि द्वितीयं च वधूमाः पुत्रम् उत्पादय आशु वै। ऋतुकाले अथ सम्प्राप्ते व्यासेन सह सङ्गता तथा च अम्बालिका रात्रौ गर्भं नारी ददारसा सोऽपि पाण्डुः सुतः जातः राज्ययोग्यः न सम्मतः पुत्रार्थे प्रेरयामास। वर्षान्ते च पुनर्वधूम् आहूय च ततो व्यासं सम्प्रार्थ्य मुनिसत्तमं प्रेषयामास। रात्रौ सा शयाना आहारम् उत्तमम् न गता च वधूः तत्र प्रेष्या सम्प्रेषिता तया तस्यां च विदुरः जातः दास्यां धर्म अंशतः शुभः। एवं व्यासेन ते पुत्राः धृतराष्ट्रादयः त्रयः उत्पादिताः महावीराः वंशरक्षणहेतवे। एतद्वः सर्वमाख्यातं तस्य वंशसमुद्भवं व्यासेन रक्षितः वंशः भ्रातृधर्मविदा अनगाः इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्र्यां संहितायां प्रथमस्कन्धे धृतराष्ट्रादीनाम् उत्पत्तिवर्णनं नाम 20ोऽध्यायः। प्रथमस्कन्धः समाप्तः।